ताज़ा तरीन अपलोड्स की नोटिफिकेशन हासिल करने के लिए हमारे चैनल को सब्सक्राइब करें और साथ में दिए गए घंटी के निशान को दबाना ना भूलें। ओम श्रीमन्नारायणाय नमः। अथ श्री विष्णु पुराणं प्रथमो अंशः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। अथ प्रथमोऽध्यायः। ग्रंथ का उपोद्घात। श्री सूत उवाच ओं पराशरं मुनिवरं कृतपौर्वान्यक्रियं मैत्रेय्या परिपप्रच्छ प्रणिपत्याभिवाद्य च त्वत्तो हि वेदाध्ययनमधीतमखिलं गुरो धर्मशास्त्राणि सर्वाणि तथाङ्गानि यथाक्रमम् त्वत्प्रसादान् मुनिश्रेष्ठ मामन्येन कृतश्रमम् वक्ष्यन्ते सर्वशास्त्रेषु प्रायशोऽप्येऽपि विद्विषः सोऽहमिच्छामि धर्मज्ञं श्रोतुं त्वत्तो यथा जगत् बभो यश्च यथा महाभाग भविष्यति यन्मयं च जगद्ब्रह्माण्यच्च चराचरम् लीनमासीत् यथा यत्र लयमेष्यति यत्र च यत्प्रमाणानि भूतानि देवादीनां च सम्भवम् समुद्र पर्वतानां च संस्थानं च यथा भुवः सूर्यादीनां च संस्थानं प्रमाणं मुनिसत्तमः देवादीनां तथा वंशान् मून्मन्वन्तराणि च कल्पान् कल्पविभागांश्च चातुर्युगविकल्पितान् कल्पान्तस्य स्वरूपं च युगधर्माश्च कृत्स्नसः देवर्षि पार्थिवानां च चरितं यन्महामुने वेदशास्त्र प्रणयनं यथावद्ध्याय सकृतं धर्माश्च ब्राह्मणादीनां तथा चाश्रमवासिनां श्रोतुमिच्छाम्यहं सर्वं त्वत्तो वसिष्ठनन्दनः ब्रह्मप्रसाद प्रवणं कुरुष्व मयि मानसं येनाहमेतज्जानेयं तत्प्रसादान् महामुने। श्रीपराशर उवाच साधु मैत्रेय धर्मज्ञ स्मारितोऽस्मि पुरातनं पितो पिता मे भगवान् वसिष्ठो यदुवाचः विश्वामित्र प्रयुक्तेन रक्षसा भक्षितः पुरा सुतस्तातस्ततः क्रोधो मैत्रेयान्भून्महातुलः ततोऽहं रक्षसां सत्रं विनाशाय समारभम् भस्मीभूताश्च शतशस्तस्मिन्नस्त्रे निशाचराः ततः सङ्क्षेयमाणेषु तेषु रक्षस्व शेषतः मामुवाच महाभागो वसिष्ठो मत्पितामहः अलमत्यन्तकोपेन तातमन्युमिमं जहे रक्षसानापरध्यन्ते पितुस्ते विहितं हि तत् मूढानामेव भवते क्रोधो ज्ञानवतं कुतः हन्यते तात्कः केन यतः स्वकृतभुक्पुमान् सञ्चितस्यापि महता वत्सक्लेशेन मानवे यशस्तपसश्चैव क्रोधो नाशकरः परः स्वर्गापवर्गव्यासेद्धः कारणं परमर्षयः वर्जयन्ति सदा क्रोधं तातमा तद्वशो भव अलं निशाचरैर्दग्धैर्दारैरन्पकारिभिः सत्रं ते विरमत्वेत क्षमासारा हि साधवः एवं तातेन तेनाहं मनुनीतो महात्मना उपसंहृतवान् सत्रं सद्यस्तद्वाक्य गौरवात् ततः प्रेता स भगवान् वसिष्ठो मुनिसत्तमः सम्प्राप्तश्च तदा तत्र पुलस्त्यो ब्रह्मणः सुतः पितामहेन दत्तार्घ्य कृतासन परिग्रहः मामुवाच महाभागो मैत्रेय्या पुलहाग्रजः पुलस्त्य उवाच वैरे महति यद्वाक्याद्गुरोरद्याश्रिता क्षमा त्वया तस्मात् समस्तानि भवन् शास्त्राणि वेत्स्यसे सन्ततिर्न ममोच्छेदः क्रुद्धेनापि यतः कृतः त्वया तस्मान् महाभाग ददाम्यन्नं महावरम् पुराणसहिता कर्ता भवान् वत्सा भविष्यते देवता पारमार्थ्यं च यथावद्वेत्स्यते भवान् प्रवृत्ते च निवृत्ते च कर्मण्यस्तमला मतिः मत्प्रसादात् संदिग्धा तव वत्सा भविष्यते ततश्च प्राह भगवान् वसिष्ठो मे पितामहः पुलस्त्येन यदुक्तं ते सर्वमेतद् भविष्यति इति पूर्वं वसिष्ठेन पुलस्तेन च धीमता यदुक्तं तत्स्मृतिं याते तत्प्रश्नादखिलं मम सोऽहं वदाम्यशेषं ते मैत्रेय्या परिपृच्छते पुराणसंहितां सम्यक् तां निबोध यथा तथं विष्णु शकाताद्दद्भुतं जगत्तत्रैव च स्थितं स्थिते संयमकर्तासो जगतोऽस्य जगच्च सः। इति श्रीविष्णुपुराणे प्रथमे अंशे प्रथमोऽध्यायः। अथ द्वितीयोऽध्यायः। 24 तत्वों के विचार के साथ
जगत के उत्पत्ति क्रम का वर्णन और विष्णु की महिमा। श्री पराशर उवाच अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूप रूपाय विष्णवे सर्वजिष्णवे नमो हिरण्यगर्भाय हरये शंकराय च वासुदेवाय ताराय सर्गस्थित्यन्तकारिणे एकानेकस्वरूपाय स्थूल सूक्ष्मात्मने नमः अव्यक्ताव्यक्तरूपाय विष्णवे मुक्तिहेतवे सर्गस्थिति विनाशानां जगतो यो जगन्मयः मूलभूतो नमस्तस्मै विष्णवे परमात्मने आधारभूतं विश्वास्याप्यणीयां समणीयसाम् प्रणम्य सर्वभूतस्थमच्युतं पुरुषोत्तमं ज्ञानस्वरूपमत्यन्तं निर्मलं परमार्थतः तमेवार्थस्वरूपेण भ्रान्तिदर्शनतः विष्णुं ग्रसिष्णुं विश्वस्य स्थितौ सर्गे तथा प्रभुं प्रणम्य जगतामेषामजमक्षयमव्ययम् कथयामि यथा पूर्वं दक्षाद्यर्मुनिसत्तमै पृष्ठा प्रोवाच भगवान् नब्जयो ने पितामहः तश्चेक्षोऽयं पुरुत्साय भूभुजे नर्मदा तटे सारस्वताय तेनापि मह्यं सारस्वतेन च परपराणां परम परमात्मात्म संस्थितः रूपवर्णादि निर्देश विशेषण विवर्जितः अपक्षय विनाशाभ्यां परिणामार्थ जन्मभे वर्जिता शक्यते वक्तुं य सदास्तेति केवलम् सर्वत्रासो समस्तं च वसत्यत्रेति वै यतः तथा स वासुदेवेते विद्वद्भिः परिपठ्यते तद्ब्रह्म परमं नित्यमजमक्षयमक्षयम् एकस्वरूपं तु सदा हेयाभावाच्च निर्मलम् तदैव सर्वमेवेतत् व्यक्ताव्यक्तस्वरूपवत् तथा पुरुषरूपेण कालरूपेण च स्थितम् परस्य ब्रह्मणो रूपं पुरुषा प्रथमं द्विजा व्यक्ताव्यक्ते तथैवान्ये रूपे कालस्तथा परम् प्रधानपुरुष व्यक्त कालानां परमं हि यत् पश्यन्ते सूरय शुद्धं तद् विष्णु परमं पदम् प्रधानपुरुष व्यक्त कालास्तु प्रविभागशः रूपाणि स्थिति सर्गान्त व्यक्ति सद्भाव हेतवः व्यक्तं विष्णुस्तथा व्यक्तं पुरुष काल एव च क्रीडतो बालकस्यैव चेष्टां तस्य निशामयः अव्यक्तं कारणं यत्तत् प्रधानं रससत्तमे प्रोच्यते प्रकृति सूक्ष्म नित्यं सदसदात्मकम् अक्षयं नान्यधारायं मेयजं मजरं ध्रुवं शब्दस्पर्शविहीनं तद् रूपादिभिरहितं त्रिगुणं तज्जगद्योनि नरादि प्रवाप्यहम् तेनाग्रे सर्वमेवासिद् व्याप्तं वै प्रलयादनु वेदवादविदो विद्वन्नियन्तां ब्रह्मवादिनः पठन्ते चेतमेवार्थं प्रधान प्रतिपादकम् नाहो न रात्रे न नभो नभो मे नास्तित्तमो ज्योतिरभोच्च नान्यत् श्रोतादिबुद्ध्यानुपलभ्यमेकं प्रधानिकं ब्रह्मपुपास्तदासीत् विष्णु स्वरूपा परतो हिते द्वे रूपे प्रधानं पुरुषश्च विप्र तस्यैव तेन्येन धृतेव युक्ते रूपान्तरं तद्विजकालसंज्ञम् प्रकृतौ संस्थिता व्यक्ता मतेता प्रलेतु यत् तस्मात् प्राकृतसंज्ञोऽयमुच्यते प्रतिसञ्चर अनादिर्भगवान् कालो नान्तोऽस्याद्विज विद्यते अव्यवच्छिन्नास्तदत्वेते सर्गस्थित्यन्तसंयमा गुणसाम्ये ततस्तस्मिन् पृथक् पुंसद् व्यवस्थिते कालस्वरूपं तद्विष्णुर्मैत्रेयं परिवर्तते ततस्तो तत्परं ब्रह्म परमात्मा जगन्मयः सर्वगः सर्वभूतेश सर्वात्मा परमेश्वरः प्रधानपुरुषो चापि प्रविश्यात्मेच्छया हरेः क्षोभयामास सम्प्राप्ते सर्वकाले व्यवयो यथा सन्निधिमात्रेण गन्धक्षोभाय ज्ञायते मनसो नोपकर्तृत्वात् तथा सो परमेश्वरः स एव क्षोभको ब्रह्मन् क्षोभ्यश्च पुरुषोत्तमः स संकोच विकासाभ्यां प्रधानत्वेऽपि च स्थितः विकासाणुस्वरूपैश्च ब्रह्मरूपादिभिस्तथा व्यक्तस्वरूपश्च तथा विष्णु सर्वेश्वरेश्वरः गुणसाम्यात् तस्तस्मात् क्षेत्रज्ञाधिष्ठात् मुने गुणव्यञ्जन सम्भूते सर्गकाले द्विजोत्तमः प्रधानतत्त्वमद्भूतं महन्तं तत्समावृणोत् सात्विको राजसश्चैव तामसश्च त्रिधा महान् प्रधानतत्त्वेन समं त्वचा बीजमिवावृतं वैकारिकस्तेजसश्च भूतादिश्चैव तामसः त्रिविधोऽयम् अहङ्कारो महतत्वाद्दजायत भूतेन्द्रियाणां हेतुस्त त्रिगुणान् महामुने यथा प्रधानेन महान् महता सा तथा वृतः भूतादिस्तु विकुर्वण शब्दतन्मात्रकं ततः ससर्ज शब्दतन्मात्रादाकाशं शब्दलक्षणं शब्दमात्रं तथाकाशं भूतादि सममावृणोत् आकाशस्तु विकुर्वाणं स्पर्शमात्रं ससर्जः
बलवान् नभवयद्वायोस्तत्पर्शो गुणो मतः आकाशं शब्दमात्रं तु स्पर्शमात्रं समावृणोत् ततो वायुरपि कुर्वाणो रूपमात्रं ससर्जः ज्योतिरुत्पद्यते वायोस्तद्रूपा गुणमुच्यते स्पर्शमात्रं तु वै वायो रूपमात्रं समावृणोत् ज्योतिश्चापि विकुर्वाणं रसमात्रं ससर्जः सम्भवन्ति ततोऽम्भासे रसाधाराणि तानि च रसमात्राणि चाम्बांसे रूपमानं समावृणोत् विकुर्वाणानि चाम्बांसे गन्धमात्रं ससर्जिरे संघातो जायते तस्मात् तस्य गन्धो गुणो मतः तस्मिंस्तु तन्मात्रं तेन तन्मात्रता स्मृता तन्मात्रण्य विशेषाणि अविशेषास्ततो हिते न शान्ता नापि घोरास्ते न मूढाश्च विशेषिणः भूतत्तन्मात्र सर्गोऽयम् अहङ्कारात् तु तामसात् तेजसानिन्द्रियाण्याहुर्दैवा वैकारिकादश एकादशं मनश्चात्र दैवा वैकारिका स्मृताः त्वक्चक्षुर्नासिका जिह्वा श्रोत्रमत्र च पञ्चमम् शब्दादीनान्मवाप्त्यर्थं बुद्धियुक्तानि वेद्विजः पायुपस्थो करोपादो वाक्च मैत्रेय पञ्चमी विसर्गशिल्पगत्युक्ते कर्म तेषां च कथ्यते आकाश वायु तेजांसे सलिलं पृथिवी तथा शब्दादिविर्गुणे ब्रह्मन् संयुक्तान्युत्तरोत्तरे शान्ता घोराश्च मूढाश्च विशेषास्तेन ते स्मृताः नानावेद्या पृथग्भूतास्ततस्ते संहतिं विना नाश कुर्वन् प्रजा स्रष्टुं समागम्य तस्नसः समेत्यान्योन्य संयोगं परस्पर समाश्रयाः एकसङ्घातलक्ष्याश्च सम्प्राप्येकमशेषतः पुरुषाधिष्ठितत्वचा च प्रधानानुग्रहेण च महदाद्या विशेषान्ता घण्डमुत्पादयन्ति ते तत्क्रमेण विवृद्धं सज्जलबुद्बुद्वत्सदं भूतेभ्युण्डमहाबुद्धे महदुत्तत्केशयं प्राकृतं ब्रह्मरूपस्य विष्णुस्थानमनुत्तमं तत्राव्यक्तस्वरूपसो व्यक्तरूपो जगत्पतेः विष्णुर्ब्रह्मस्वरूपेण स्वयमेव व्यवस्थितः मेरुरुल्बमभूतस्य जरायुश्च महीधराः गर्भोदकं समुद्राश्च तस्यासुन सुमहात्मनः सात्रिद्वीपसमुद्राश्च स ज्योतिर्लोकसङ्ग्रहः तस्मिन्नण्डे भवद्विप्र सदैवासुरमानुषः वारिवह्न्यनिलाकाशेस्ततो भूतादिना बहिः वृतं दशगुणैरण्डं भूतादिर्महता तथा अव्यक्तेनावृतो ब्रह्मस्ते सर्वे सहितो महान् एभिरावरणैरण्डं सप्तभिः प्राकृते वृतं नारिकेलफलस्यान्तं बीजं भाग्यतलेरिव जुषन् रजो गुणं तत्र स्वयं विश्वेश्वरो हरिः ब्रह्मा भूत्वास्त जगतो विसृष्टो सम्प्रवर्तते श्रेष्ठं चापात्यनुयुगं यावत् कल्पविकल्पिना सत्त्ववृत् भगवान् विष्णुर्प्रमेय पराक्रमः तमोद्रेके च कल्पान्ते रुद्ररूपे जनार्दनः मैत्रेयाखिलभूतानि भक्षयत्यतिदारुणः भक्षयित्वा च भूतानि जगत्ये कर्णवीकृते नागपर्यङ्कशयने शेते च परमेश्वरः प्रबुद्धश्च पुनः सृष्टिं करोति ब्रह्मरूपधृक् सृष्टिस्थित्यन्तकरणीं ब्रह्म विष्णु शिवात्मिकां ससंज्ञां याति भगवान्नेक एव जनार्दनः स्रष्टा सृजति चात्मानं विष्णुं पाल्यं च पाति च उपसंह्रियते चान्ते संहर्ता च स्वयं प्रभुः पृथिव्यापतथा वायो वायुराकाश एव च सर्वेन्द्रियान्तःकरणं पुरुषाख्यं हि यज्जगत् स एव सर्वभूतात्मा विश्वरूपो यतो व्ययः सर्गादिकं तु तस्यैव भूतस्थमुपकारकं स एव सृज्य सर्गकर्ता स एव पात्यति च पाल्यते च ब्रह्माद्यवस्थाभिरशेषमूर्तिं विष्णुर्वरिष्ठो वरदो वरेण्यः इति श्रीविष्णुपुराणे प्रथमे अंशे द्वितीयोऽध्यायः। अथ तृतीयोऽध्यायः ब्रह्मादि की आयु और काल का स्वरूप। श्री मैत्रेय उवाच निर्गुणस्य प्रमेयस्य शुद्धस्याप्यमलात्मनः कथं सर्गादिकर्तृत्वा ब्रह्मणोऽभ्युपगम्यते। श्रीपराशर उवाच शक्तयः सर्वभावानाम् अचिन्त्य ज्ञानगोचराः यतो तो ब्राह्मणस्तातो सर्गाद्याभावशक्तयः भवन्ते तपतां श्रेष्ठा पावकस्य यथोष्णता तन्निबोध यथा सर्गे भगवान् सम्प्रवर्तते। नारायणाख्यो भगवान् ब्रह्मा लोकपितामहः उत्पन्न प्रोच्यते विद्वान् नित्यमेवोपचारतः निजेन तस्य मानेन आयुर्वर्षशतं स्मृतं तत्पराख्यं तदर्धं च परार्धमभिधीयते। कालस्वरूपं विष्णोश्च जन्मयोक्तं तवानघ
तेन तस्य निबोधत्वं परिणामोपपादनम् अन्येषां चैव जन्तूनां चराचरणम् चराश्च ये भूभृद्भूत्सागरादेनाम् अशेषेणां च सत्तमः काष्ठा पञ्चाशदाख्याता निमेषा मुनिसत्तमा काष्ठा 30 कला 30 कला मुहूर्तके विधे तावत् संख्येरहोरात्र मुहूर्तर्मानुषं स्मृतम् अहोरात्राणि तावन्ते मास पक्षद्वयात्मकः ते षड्भिरयनं वर्षं द्वयने दक्षिणोत्तरे अयनं दक्षिणं रात्रिर्देवानामुत्तरं दिनम् दिव्यर्वर्षा सहस्रस्तु कृतत्रेतादिसङ्गितम् चतुर्योगं 12 निबोध मे 4 3 2 चैकं कृतादिशुधाक्रमम् दिव्याब्दानां सहस्राणि युगेष्वाहो पुराविदः तत्प्रमाणे शतै सन्ध्या पूर्वा तत्राभिधीयते सन्ध्याश्चैव तत्तुल्यो युगस्यानन्तरो हि सः सन्ध्यासयोरन्त्यर्कालो मुनिसत्तमः योगाख्यासतु विज्ञेय कृतत्रेतादिसङ्गितः कृतं त्रेता द्वापरश्च कलिश्चैव चतुर्युगम् प्रोच्यते तत्सहस्रं च ब्रह्मणो दिवसं मुने ब्रह्मणो दिवसे ब्रह्मन् मनवस्तु 14 भवन्ते परिमाणं च तेषां कालकृतं शृणु सप्तर्षयाप्सुरा शक्रो मनुस्तत्सु नवो नृप एककाले हि सृज्यन्ते संह्रियन्ते च पूर्ववत् चतुर्युगाणां संख्याता साधिका ह्येकसप्ततिः मनवन्तरं मनोकाल सुरादीनां च सत्तमः 800 दिव्यया संख्यया स्मृतम् 250 तथान्यानि सहस्राण्यधिकानि तु 30 कोट्यास्तु सम्पूर्णा संख्याता संख्यया द्विज 67 नियुतानि महामुने 20 सहस्राणि कालोऽयमधिकं विना मनवन्तरस्य संख्येयं मानुषैर्वत्सरैर्द्विज 14 गुणो ह्येषा कालो ब्रह्मा महस्मृतम् ब्रह्मो नैमित्तिको नाम तस्यान्ते प्रतिसञ्चरः तदा हेतयते सर्वत्रैलोक्यं भूर्भुवादिकम् जनं प्रयान्ति तापार्ता महर्लोकनिवासिनः एकार्णवे तु त्रैलोक्ये ब्रह्मा नारायणात्मकः भोगशय्यां गतः शेते त्रैलोक्यग्रासबृंहितः जनस्थैर्योगिभिर्देवश्चिन्त्यमानोऽब्जसम्भवः तत्प्रमाणं हितां रात्रिं तदन्ते सृजते पुनः एवं तो ब्रह्मणो वर्षमेवं वर्षशतं च यत् शतं हेतस्य वर्षाणां परमायुर्महात्मनः एकमस्य व्यतीतं तो परार्धं ब्रह्मणो नघ तस्यान्ते भुवनमहाकल्पा पद्म इत्यभिविश्रुतः द्वितीयस्य परार्धस्य वर्तमानस्य वै द्विज वाराह इति कल्पोऽयं प्रथमः परिकीर्तितः इति श्रीविष्णुपुराणे प्रथमे अंशे तृतीयोऽध्यायः। अथ चतुर्थोऽध्यायः। ब्रह्मा जी की उत्पत्ति, वराह भगवान द्वारा पृथ्वी का उद्धार और ब्रह्मा जी की लोक रचना। श्री मैत्रेय उवाच ब्रह्मा नारायणाख्यासो कल्पादो भगवान् यथा ससर्ज सर्वभूतानि तदा चक्ष्व महामुने। श्री पराशर उवाच प्रजा ससर्ज भगवान् ब्रह्मा नारायणात्मकः प्रजापतिर्पतिर्देवो तथा तन्मे निशामय अतीतकल्पावसाने निशासुप्तोत्थितः प्रभुः सत्त्वोद्रिक्तस्तथा ब्रह्मा शून्यं लोकमवेक्षत नारायण परो चिन्त्य परेषामपि स प्रभुः ब्रह्मस्वरूपे भगवान् ननादे सर्वसम्भवः इमं चोदाहरन्त्यन्त्र श्लोकं नारायणं प्रति ब्रह्मस्वरूपिणं देवं जगता प्रभवाप्ययम् आपो नारा इति प्रोक्ता आपो वै नरसूनवः अयनं तस्य तापूर्वं तेन नारायण स्मृतः तोयान्तं स्थां महिं ज्ञात्वां जगत्ये कर्णवे कृते अनुमानादुद्धारं कर्तुकाम प्रजापतेः अकरो स्वत्तनुर्मन्या कल्पादिषु यथा पुरा मत्स्यकूर्मादिकां तद्वद्वराहं वपुरा स्थितः वेदयज्ञमयं रूपमशेषा जगतः स्थितौ स्थितस्थिरात्मा सर्वात्मा परमात्मा प्रजापतेः जनलोकगतैस्तस्मिन् सैदसद्काद्यविरष्टुतः प्रविवेश तदातो यामात्माधारो धराधरः निरीक्ष्य तं तदा देवे पातालतलमागतम् तुष्टाव प्रणता भूत्वा भक्तिनम्रा वसुन्धरा पृथिव्यो उवाच नमस्ते पुण्डरीकाक्ष शङ्खचक्र गदाधर मामुद्धरस्मादद्यात् त्वं त्वत्तोऽहं पूर्वमुत्थिता त्वयाहमुद्धृतां पूर्वं त्वन्मयाहं जनार्दनः तथान्यानि च भूतानि गगनाद्यन्यशेषतः नमस्ते परमात्मात्मा पुरुषात्ममन्नमस्तुते प्रधानव्यक्तभूताय कालभूताय ते नमः
त्वं कर्ता सर्वभूतानां त्वं पाता त्वं विनाशकृत् सर्गादिषु प्रभो ब्रह्म विष्णुरुद्रात्मकरूपधृक् सम्भक्षयित्वा सकलं जगत्ते कर्णवीकृते शेषे त्वमेव गोविन्द चिन्त्यमानो मनीषिभिः भवतो यत्परं त्वत्ता तन्न जानाति कश्चन अवतारेषु यद्रूपं तदर्चन्ते दिवोकसः त्वामाराध्यं परं ब्रह्म ज्ञाता मुक्तिं मुमुक्षवः वासुदेवमनाराध्य को मोक्षं समवाप्स्यते यत्किञ्चित् मनसा ग्राह्यं यद्ग्राह्यं चक्षुरादिभिः बुद्ध्या च यत्परिच्छेद्यं तद्रूपमखिलं तव त्वन्मयाहं त्वदाधारा स्वसृष्टा त्वत्समाश्रया माधवेमिति लोकोऽयम् अभिधत्ते ततो हिमां जयाखिल ज्ञानमया जय स्थूलमया व्ययः जयानन्ता जया व्यक्ता जय व्यक्तमय प्रभो परापरात्म विश्वन् मञ्जया यज्ञपते नघ त्वं यज्ञस्त्वं वषट्कारस्त्वमोङ्कारस्त्वमग्नयः त्वं वेदास्तं तदङ्गानि त्वं यज्ञपुरुषो हरे सूर्यादयो ग्रहस्तारा नक्षत्राण्यखिलं जगत् मूर्तामूर्तम दृश्यं च पुरुषोत्तम यच्चोक्तं यच्च नैवोक्तं मयात्र परमेश्वर तत्सर्वं त्वं नमस्तुभ्यं भूयो भूयो नमो नमः श्रीपराशर उवाच एवं संस्तूयमानस्तु पृथिव्या धरणीधरः सामस्वरधनी श्रीमान् गर्ज परिघर्घर्घरम् ततः समुक्षिप्यधरं सुदष्ट्रया महावराह स्फुटपद्मलोचनः रसातलादुत्पलपत्रसन्निभ समुत्थितो नील इवाचलो महान् उत्तिष्ठिता तेन मुखानिलाहतम् तत्सम्भवाम्भोजनलोकसंश्रयान् प्रक्षालयामास हितान् महाद्युतीन् सनन्दनादेन्नपकल्मसान्मुनीन् प्रयान्तितो यानि खुराग्रवीक्षत रसातले कृतशब्दसन्तते श्वासानिलास्ता परिता प्रयान्ते सिद्धा जनेन यता वसन्ते उत्तिष्ठतस्य जलदाद्रकुक्षे महावराहस्य महिं विगृह्य विधुन्वतो वेदमयं शरीरं रोमान्तरस्था मुनयस्तुवन्ते तं तुष्टुवुस्तोषपरेतचेतसो लोके जनये निवसन्ति योगिनः सनन्दनाद्यायति नम्रकन्धरा धराधरं धीरतरुद्धरेक्षणं जयेश्वराणां परमेश केशव प्रभो गदा शङ्खधरास्ते चक्रधृक् प्रसूतिनाशस्थितिहेतुरीश्वर त्वमेव नान्यत् परमं च यत्पदम् पादेषु स्वेदास्तव यत्र दृष्टं दन्तेषु यज्ञातिशयश्च वक्त्रे हुताशजिह्वोऽसि तनुरुहाणे दर्भा प्रभो यज्ञपुमस्त्वमेव विलोचने रात्रिहते महात्मता सर्वाश्रयं ब्रह्म परं शिरस्ते सूक्तान्यनेषाणि सटाकलापो घ्राणं समस्तानि हविंषि देव स्रक्तुण्डसामस्वरधीरनाद प्राग्वंशिकायाखिलसत्रसन्धे पूर्तिश्च धर्मश्रवणोऽसि देव सनातनात्मन् भगवन् प्रसीद पदक्रमाक्रान्तभुवं भवन्त मादिस्थितं चाक्षर विश्वमूर्ते विश्वस्य विद्मा परमेश्वरोऽसि प्रसीदनाथोऽसि परावरस्य दष्ट्राग्रविन्यस्तमशेषमेतद् भूमण्डलं नाथ विभाव्यते ते विगाहत पद्मवनं विलग्नं सरोजिनी पत्रमिवोढपङ्कम् द्यावा पृथिव्यो रतुलप्रभाव यदन्तरं तद्वपुषा तवैव व्याप्तं जगद्व्याप्तिमथमदीप्ते हिताय विश्वस्य विभो भवत्वम् परमार्थत्वमेवैको नान्योऽस्ति जगतपते तवेष महिमा येन व्याप्तमेतच्चराचरम् यदेतदृश्यते मूर्तमेतज्ज्ञानात्मसंस्तव भ्रान्तिज्ञानेन पश्यन्ति जगद्रूपमयोगिनः ज्ञानस्वरूपमखिलं जगदेतद्बुद्धयः अर्थस्वरूपं पश्यन्तो भ्राम्यन्ते मोहसम्पूर्वे ये तु ज्ञानविदा शुद्धा चेतसस्तेऽखिलं जगत् ज्ञानात्मकं प्रपश्यन्ते त्वद्रूपं परमेश्वर प्रसेदं सर्वसर्वात्मन् वासाय जगतामिमाम् उद्धरो वेम मेयात्मन् छन्नोद्देय्यब्जलोचनः सत्त्वोद्रिक्तोऽस्ति भगवन् गोविन्दं पृथिवीमिमाम् समुद्धरभवायेष शत्रोद्देय्यब्जलोचनः सर्गप्रवृत्ति भवतो जगतामुपकारिणि भवत्येषा नमस्तेषु शत्रौ देय्यब्जलोचनः श्रीपराशर उवाच एवं संस्तूयमानस्तु परमात्मा महीधरः उज्जहारक्षितिं क्षिप्रं न्यस्तवांश्च महम्भसे तस्योपरि जलौघस्य महते नौरिव स्थिता वित्तवात्वात्तु देहस्य न महीयाति सम्प्लवम् तथा क्षितिं समां कृत्वा पृथिव्यां शोचिनोद्गिरीन्
यथा विभागं भगवान् ननादे परमेश्वरः प्राक्सर्ग दग्ध नखिलान् पर्वतान् पृथिवीतले अमोघेन प्रभावेण ससर्जामोघवञ्चितः भो विभागं ततः कृत्वा सप्तद्वीपान्यथात्तमम् भूराद्यांश्चतुरो लोकान् पूर्ववत्सककल्मष ब्रह्मरूपधरो देवस्ततोऽसो रजसावृतः चकार सृष्टिं भगवांश्चक्रतुर्वक्त्रधरो हरिः निमित्तमात्रमेवासौ सृज्यानां सर्गकर्मणि प्रधानकारणे भूता यतो वै सृज्य शक्तयः निमित्तमात्रं भुक्त्वैवं नान्य किञ्चिदपेक्षते नीयते तपतां श्रेष्ठा स्वशक्त्या वस्तुताम् इति श्रीविष्णुपुराणे प्रथमे अंशे चतुर्थोऽध्यायः। अथ पंचमोऽध्यायः अविद्यादि विविध सर्गों का वर्णन। श्री मैत्रेय उवाच यथा ससर्ज देवसो देवर्षि पितृदानवान् मनुष्यत्रिज्य भिक्षादिन् भुव्यो मस्य लोकसः यद्गुणं यत्स्वभावं वा यद्रूपं च जगद्विजः सर्गादौ सृष्टवान् ब्रह्म तन्ममाक्षक्ष्व कृष्णसः। श्रीपराशर उवाच मैत्रेय कथयाम्येतत् शृणुस्व सुसमाहितः यथा ससर्ज देवसो देवादीनखिलान् विभुः सृष्टिं चिन्तयतस्तस्य कल्पादिषु यथा पुरा अबुद्धिपूर्वकः सर्ग प्रादुर्भूतस्तमोमयः तमो मोहो महामोहस्तामिस्रो यन्ददङ्गितः अविद्या पञ्च परवेशां प्रादुर्भूता महात्मनः पञ्चधावस्थितः सर्गो ध्यायतो प्रतिबोधवान् बहिरन्तो प्रकाशश्च संवृतात्मा नगात्मकः मुख्या नगायत प्रोक्ता मुख्य सर्ग ततस्त्वयम् तं दृष्ट्वा साधकं सर्गमन्यत परं पुनः तस्या विद्यायत सर्गस्तिर्यक् स्तोत्राभ्यवर्तत यस्मात् तिर्यक् प्रवृत्तिः सा तिर्यक् स्त्रोतास्ततः स्मृतः पश्वादयस्ते विख्यातास्ततः प्रायाय वेदिनः उत्पथः ग्राहिणश्चैव ते ज्ञाने ज्ञानमानिनः अहङ्कृता अहमाना अष्टविंशद्वदात्मका अन्तःप्रकाशास्ते सर्वे आवृताश्च परस्परम् तमप्यासाधकं मत्वा ध्यायतोऽन्यस्ततो भवत् ऊर्ध्वस्थ्रोता तृतीयस्थो सात्विकोर्धमवर्ततः ते सुखप्रेति बहुला बहिरन्तस्त्वनावृताः प्रकाशा बहिरन्तश्च ऊर्ध्वस्थ्रोतोत्तवो स्मृता तुष्टा मनस्तृतीयस्थो देवसर्गस्तु सस्मृतः तस्मिन् सर्गे भवत्प्रीतिर्निष्पन्ने ब्रह्मणस्तदा ततोऽन्यासा तदा दद्यौ साधकं सर्गमुत्तमम् असाधकांस्तु तद्ज्ञात्वा मुख्यसर्गातिसम्भवान् तथा विद्यायतस्तस्या सत्याभिद्यायिनस्ततः प्रादुर्बभूव चाव्यक्ताद्वाक्योतोस्तास्तु साधकः यस्माद्दर्वाग्व्यतर्वन्तां चतुर्वाक्स्रोतसस्तुते ते च प्रकाश बहुलास्तमोद्रिक्ता रजोऽधिकाः तस्मात् ते दुःख बहुला भूयो भूयश्चकारिणः प्रकाशा बहिरन्तश्च मनुष्या साधकास्तुते इत्येते कथिता सर्गा षडत्र मुनिसत्तमा प्रथमो महता सर्गो विज्ञेयो ब्रह्मणस्तु सः तन्मात्राणां द्वितीयश्च भूतसर्गो हि सस्मृतः वैकारिकस्तृतीयस्तु सर्ग इन्द्रियिकस्मृतः इत्येषः प्राकृतः सर्गः सम्भूतो बुद्धिपूर्वकः मुख्यसर्गश्चतुर्थस्तु मुख्यावस्थावरस्मृताः तिर्यक् स्तोत्रातु यः प्रोक्तस्तिर्यग्योऽन्यस उच्यते तदूर्ध्वस्त्रोतसो षष्ठो देवसर्गस्तु संस्मृतः ततुर्वाक्स्त्रोतसां सर्गः सप्तमः स तु मानुषः अष्टमोऽनुग्रहः सर्गः सात्विकस्तामसश्च सः पञ्चेते वैकृता सर्गा प्राकृतास्तोत्रय स्मृताः प्राकृतो वैकृतश्चैव कौमारो नवमस्मृतः इत्येते वै समाख्याता नवसर्गा प्रजापतेः प्राकृता वैकृताश्चैव जगतो मूलहेतवः सृजतो जगदीशस्य किमन्यत् श्रोतुमिच्छसि। श्रीमैत्रेय उवाच सन्तोत्पात्कथितः सर्गो देवादीनां मुने त्वया विस्तरान् श्रोतुमिच्छामि त्वत्तो मुनिवरोत्तम। श्रीपराशर उवाच कर्मभिर्भाविता पूर्वे कुशला कुशलस्तुताः ख्यात्यात्तयाभ्यनिमृक्ता संहारेऽप्युपसंहृताः स्थावरान्तासुराद्यास्तु प्रजा ब्रह्मश्चतुर्विधा ब्रह्मणा कुर्वत सृष्टिं जज्ञिरे मानसास्तुताः ततो देवासुरप्रत्यन् मनुष्यांश्च चतुष्टयम् शिश्रेक्षोरम्बास्त्येतानि स्वामात्मानमजोजयत् योक्तात्मा मनस्तमो मात्रा युद्रिक्ता भूत् प्रजापतेः
ससृक्षोर्जगन्नाथपूर्व मसुरा जज्ञिरे ततः उत्ससर्ज ततस्तस्तां तमो मात्रात्मिकां तनुम् सा तु त्यक्ता तनुस्तेन मैत्रेय्या भूतविभावरे ससृक्षुरनद्येहस्ता प्रेतिमापस्ततः सुरा सत्त्वोद्रिक्ता समुद्भूता मुखतो ब्रह्मणो द्विजा त्यक्ता सापि तनुस्तेन सत्त्वप्रायमभुद्दिनम् ततो हे बलिनो रात्रा वसुरा देवता दिवा सत्त्वमात्रात्मिकामेव ततोऽन्या जगृहे तनुम् पितृवन् मन्यमानस्य पितरस्तस्य जज्ञिरे उत्ससर्ज ततस्तान्तो पितॄन् सृष्ट्वापि स प्रभुः सा च सृष्टा भवत्सन्ध्या दिननक्तान्तरस्थिता रजो मात्रात्मिकं मन्या जगृहे सा तनुम् ततः रजो मात्रोत्कटा जाता मनुष्या द्विजसत्तमः तामप्यासु सत्याजा तनुम् सद्या प्रजापतिः ज्योत्स्नां समभवत्सापे प्राक्सन्ध्यायाभिधीयते ज्योत्स्नागमे तु बलिनो मनुष्या पितरस्तथा मैत्रेय संध्या समये तस्मादेते भवन्ति वै ज्योत्स्ना रात्रह्नि संध्या चत्वार्येतानि वै प्रभो ब्राह्मणस्तु शरीराणि त्रिगुणोपाश्रयाणि तु रजो मात्रात्मिकामेव ततोऽन्यां जगृहे तनुम् ततः क्षुद्र ब्राह्मणो जाता जज्ञे कामस्तया ततः चोक्षामानन्दकारेता सोऽसृज भगवस्ततः विरूपाश्मश्रुदा जातास्तेभ्यधावस्ततः प्रभुम् मैवं भो रक्षतामेष ये रुक्तं राक्षसास्तु ते ओचो खादाम इत्यन्ते ये ते यक्षास्तु दक्षिणात् अप्रियेण तु तान् दृष्ट्वा केशा सीर्यन्त वेधसः हेनाश्च शिरसो भूया समारोहन्त तच्छिरः सर्पणाते भवन् सर्पा हेनत्वादयः स्मृताः तथा क्रुद्धो जगत्स्रष्टा क्रोधात्मानो विनिर्मये वर्णेन कपिशेनोग्रा भूतास्ते पिशिताशना गायतुङ्गा समुत्पन्ना गन्धर्वास्तस्य तक्षणात् पिबन्तो जज्ञिरे वाचं गन्धर्वास्ते न ते द्विजा एतान् सृष्ट्वा भगवान् ब्रह्मा तच्छक्तिचोदितः तथा स्वच्छन्दतोऽन्याने भयांसि वयसो सृजत् अवयो वक्षसश्चक्रे मुखतो जास सृष्टवानुदराद्गाश्च पार्श्वभ्यां च प्रजापतिः पदभ्यां च स्वासमातङ्गात् त्रास भगवान् गवामृतान् उष्टानश्वतराश्चैव न्यकोन्नयाश्च जातयः ओषध्या फलमूलिन्यो रोमभ्यस्तस्य जज्ञिरे त्रेतायुगमुखे ब्रह्मा कल्पास्यादो द्विजोत्तमः सृष्ट्वा पश्वोषधे सम्यग् युयोजा स तदाध्वरे गौरजा पुरुषो मेषश्चाश्वास्वस्तर्गर्धपा एतान् ग्राम्या पशुनहोरा हण्याश्च निबोध मे स्वापदा द्विखुरा हस्ते वानरा पक्षि पञ्चमा ओदका पसवा षष्ठा सप्तमास्तो सरेस्त्रिपा गायत्रं च ऋचश्चैव त्रिग्वित्सोमं रथन्तरम् अग्निष्टोमं च यज्ञानां निर्ममे प्रथमान्मुखात् यजंसे त्र्यष्टुभं छन्दस्तोमं पञ्चदशं तथा बृहत्साम तथोक्तं च दक्षिणादकसृञ्मुखात् सामाने जगति छन्दस्तोमं सप्तदशं तथा वैरूपमतिरात्रं च पश्चिमादमसृजान्मुखात् एकविंशमथ वाणामाप्तोर्यामाणमेव च अनुष्टुभं च वैराजमुत्तरादसृजन्मुखात् उच्चावचानि भूतानि गात्रेभ्यस्तस्य जग्रे देवासुरपितॄन् सृष्ट्वा मनुष्याश्च प्रजापतिः तथा पुनः ससर्जादौ सङ्कल्पस्य पितामहः यक्षान् पिशाचान् गन्धर्वान् तथैवाप्सरसां गणान् नरकिन्नररक्षांसि भूयापशुमृगोरगान् अव्ययं चाव्ययं चैव यदिदं स्थाणुजङ्गमम् तत्सर्जं तदा ब्रह्मा भगवानादिकृत्प्रभु तेषां एतानि कर्माणि प्राक्सृष्ट्यां प्रतिपेदिरे तान्येव ते प्रपद्यन्ते सृज्यमाना पुनः पुनः हिंसा हिंस्रे मृदु क्रूरे धर्मा धर्मा वृतानृते तद्भाविता प्रपद्यन्ते तस्मात् तत्तस्य रोचते इन्द्रियार्थेषु भूतेषु शरीरेषु च यत्प्रभुः नानत्वं विनियोगं च धातैवं व्यसृजस्वयं नामरूपं च भूतानां कृत्यानां च प्रपञ्चनम् वेदशब्देभ्य एवादौ दैवादीनां चकारसः ऋषीणां नामधेयानि यथा वेदश्रुतानि वै तथा नियोगयोग्यानि ह्यन्येषामपि सोऽकरोत् यदर्शुर्वृत्तलिङ्गानि नानारूपाणि पर्यये दृश्यन्ते तानि तान्येव तथा भावायुगादिषु करोत्येवं विधां सृष्टिं कल्पादौ स पुनः पुनः सृक्षाशक्तियुक्तो सो सृज्यशक्ति प्रचोदितः इति श्रीविष्णुपुराणे प्रथमे अंशे पञ्चमोऽध्यायः।
अथ षष्ठोऽध्यायः चातुर्वर्ण्य व्यवस्था, पृथ्वी विभाग और अन्नादि की उत्पत्ति का वर्णन। श्री मैत्रेय उवाच अर्वाश्रोतास्तु कथितो भवता यस्तु मानुषः ब्रह्मवेन्तरतो ब्रूहि ब्रह्मात्मसृजत् यथा यथा च वर्णान् सृजत् यद्गुणाश्च प्रजापतेः यच्च ते संस्कृतं कर्म विप्रादीनं तदुच्यताम्। श्रीपराशर उवाच सत्याभिध्यायिनो पूर्वं शिश्रिक्षोर्ब्रह्मणो जगत् अजायन्त द्विजश्रेष्ठ सत्त्वोद्रिक्ता मुखात् प्रजाः वक्षसो रजसोद्रिक्तास्तथा वै ब्रह्मणो भवन् रजसा तमसा चैव समुद्रिक्तास्तथो ऋतः पदभूयामन्या प्रजा ब्रह्म ससर्ज द्विजसत्तमा तम प्रधानास्ता सर्वाश्चातुर्वर्ण्यमिदं ततः ब्राह्मण क्षत्रिया वैश्या शूद्राश्च द्विजसत्तमः पादोरुर्वक्षस्थलो मुखतश्च समुद्गताः यज्ञनिष्पतये सर्वमेतद् ब्रह्म चकार वै चातुर्वर्ण्यं महाभाग यज्ञसाधनमुत्तमम् यज्ञेराप्यायिता देवा वृष्ट्युत्सर्गेण वै प्रजाः आप्यायन्ते धर्मज्ञा यज्ञा कल्याणहेतवः निष्पाद्यन्ते नरेतैस्तु स्वधर्माभिरतैस्तदा विशुद्धाचरणोपेतैः सद्भिः सन्मार्गगामिभिः स्वर्गापवर्गो मनुष्यात् प्राप्नुवन्ते नरा मुने यच्चाभिरुचितं स्थानं तद्यान्ति मनुजा द्विजा प्रजास्तात् ब्रह्मणा श्रेष्ठाश्चातुर्वर्ण्यव्यवस्थिताः सम्यक् श्रद्धा समाचार प्रवणा मुनिसत्तमा यथेच्छावास निरताः सर्वबाधा विवर्जिताः शुद्धान्तःकरण शुद्धा कर्मानुष्ठान निर्मलाः शुद्धे च तासां मनसे शुद्धेन्तस्थंस्थिते हरौ शुद्ध ज्ञानं प्रपश्यन्ते विष्णुवाक्यं येन तत्पदम् तथा कालात्मको योऽसो सचांश कथितो हरेः सापातयत्यगं घोरमल्पमल्पात्ससारवत् अधर्म बीज समुद्धूतं तमो लोभ समुद्भवम् प्रजासुतासु मैत्रेय रागादिकमसाधकम् तथा सा सहजा सिद्धे तास्तान्नाते वजायते रसोल्लासादयश्चान्य सिद्ध्योष्टो भवन्ति याः तासु क्षीणास्व शेषास्तु वर्धमाने च पातके द्वन्द्वाभिर्भव दुःखार्तास्ता भवन्ते ततः प्रजाः ततो दुर्गाणिताश्चक्रुर्धन्वं पार्वतमोदकम् कृत्रिमं च तथा दुर्गं पुरखरवटकादिकं गृहाणे च यथा न्यायं तेषु चक्रो पुरादिषु शेतातपादिबाधानां प्रशमाय महामते प्रतेकारमिमं कृत्वा शेतादेस्ता प्रजा पुनः वार्तोपायं ततश्चक्रुर्हस्तसिद्धिं च कर्मजाम् व्रेहयश्च यवाश्चैव गोधूमाश्च वर्णवस्थिता प्रियङ्गवो युधाराश्च कौरदोषा सतेनकाः माशामुद्गामसूराश्च निष्पावासकुलक्कका आढ्यकश्चणकाश्चैव शरणौ सप्तदश स्मृताः इत्येषा औषधीनां तु ग्राम्यानां जातयो मुने औषध्यो यज्ञयाश्चैव ग्राम्यारण्याश्चतुर्दशः व्रीहयस्तयवामाशा गोधूमाश्चाणवस्तिलाः प्रियङ्गो सप्तमायेते अष्टमास्तो कुलत्थका श्यामाकास्त्वथनीवारा जर्तिला सगवेदुकाः तथा वेणुयवा प्रोक्तास्तथा मर्कटका मुने ग्राम्यारण्या स्मृता येता औषध्यस्तु चतुर्दश यज्ञनिष्पत्तये यज्ञस्तथा संहेतुरुत्तमः एताश्च सह यज्ञेन प्रजानां कारणं परम् पारावरविद प्राज्ञास्ततो यज्ञान् वितन्वते अहन्यहन्यनुष्ठानं यज्ञानां मुनिसत्तमा उपकारकरं पुंसां क्रियमाणा गशन्तिदं येषां तो कालसृष्टोऽसो पापबिन्दुर्महामुने चेतासो बभ्रधे चक्रोस्तेन यज्ञेषु मानसम् वेदबाधास्तथा वेदान्यज्ञकर्मादिकं च यत् तत्सर्वं निन्दयामासुरयज्ञव्यासेद्धकारिणः प्रवृत्ते मार्गव्युच्छित्ते कारणो वेदनिन्दकाः दुरात्मानो दुराचारा बभूवो कुटिलाशयाः संसिद्धायां तु वार्तायां प्रजा सृष्टा प्रजापतिः मर्यादां स्थापयामास यथा स्थानं यथा गुणं वर्णानामाश्रमाणां च धर्माधर्मं वृताम्बरः लोकांश्च सर्ववर्णानां सम्यक् धर्मानुपालिनां प्राजापत्यं ब्राह्मणानां संस्मृतं स्थानक्रियावतां स्थानमेन्द्रं क्षत्रियाणां संग्रामेष्वनिवर्तिनां
वैश्यानां मारुतं स्थानं स्वधर्ममनुवर्तिनां गान्धर्वं शूद्रजातेनां परिचर्यानुवर्तिनाम् अष्टाशीतिसहस्राणि मुनीनामुर्ध्वरेतसां स्मृतं तेषां तु यस्थानं तदेव गुरुवासिनां सप्तर्षीणां तु यस्थानं स्मृतं तद्वैव नौकसां प्राजापत्यं गृहस्थानां न्यासिनां रम्यसङ्गीतं योगिनाममृतं स्थानं स्वात्मसन्तोषकारिणाम् एकान्तिनः सदा ब्रह्माध्यायिनो योगिनश्च ये तेषां तु परमं स्थानं यत्तत् पश्यन्ति सूरयः गत्वा गत्वा निवर्तन्ते चन्द्रसूर्यादयो ग्रहाः अद्यापि न निवर्तन्ते द्वादशाक्षरचिन्तकाः तामेस्रमन्धतामेस्रं महारौरवरौरवौ असिपत्रवनं घोरं कालसूत्रम् अवेचिकम् विनिन्दकानां वेदस्य यज्ञव्याघातकारिणां स्थानमेतत् समाख्यातं स्वधर्मत्यग्नश्च ये इति श्रीविष्णुपुराणे प्रथमे अंशे षष्ठोऽध्यायः। अथ सप्तमोऽध्यायः। मरीचि आदि प्रजापतिगण तामसिक सर्ग स्वयंभुव मनु और शतरूपा तथा उनकी संतान का वर्णन। श्री पराशर उवाच ततो वेद्यायतस्तस्य जज्ञिरे मानसा प्रजाः तच्छरेर समुत्पन्ने कार्यस्ते करणे सह क्षेत्रज्ञा समवर्तन्त गात्रेभ्यस्तस्य धीमतः ते सर्वे समवर्तन्त ये मया प्रागुदाहृता देवाद्यस्थावरान्ताश्च त्रैगुण्य विषये स्थिताः एवं भूतानि सृष्टानि चराणि स्थावराणि च यदा स्याता प्रजा सर्वा न व्यवर्धन्त धीमतः अथान्यामानैषान् पुत्रान् सदृशानात्मनो सृजत् भृगुं पुलस्त्यं पुलहं क्रतुमङ्गिरसं तथा मरीचिं दक्षमत्रिं च वसिष्ठं चैव मानसान् नवब्रह्माण इत्येते पुराणे निश्चयं गता ख्यातिं भूतिं च सम्भूतिं क्षमां प्रीतिं तथैव च सन्नतिं च तथैवोर्जां मनसोऽह्यां तथैव च प्रसूतिं च तथा सृष्ट्वा ददौ तेषां महात्मनां पत्न्यो भवद्वमित्युक्त्वा तेषामेव तु दत्तवान् सनन्दनादयो ये च पूर्वसृष्टा तु वेदसा न ते लोके स्वसज्जन्तं निरपेक्षा प्रजासुते सर्वे तेभ्यः गतज्ञाना वीतरागा विमत्सराः तेष्वेवं निरपेक्षेषु लोकसृष्टो महात्मनः ब्रह्मणो बुनमहान् क्रोधस्त्रैलोक्यद्वनहच्छसः तस्य क्रोधात् समुद्धोता ज्वालामालाति दीपितम् ब्रह्मणो भूतदा सर्वं त्रैलोक्यमखिलं मुने भ्रकुटे कुटिला तस्य ललाटा क्रोधयत्पितात् समुत्पन्नस्तदा रुद्रो मध्यानार्क समप्रभः अर्धनारे नरवपो प्रचण्डो ते शरीरवान् विभजात्मानमित्युक्त्वा तं ब्रह्मान्तर्दधे ततः ततोक्तोऽसौ द्विधास्ते त्वं पुरुषत्वं तथा करोत् विवेद पुरुषत्वं च दशधा चैकधा पुनः सौम्या सौम्येत्तदा शान्त शान्ते स्त्रीत्वं च स प्रभुः विवेद बहुधा देव स्वरूपे रसिते स्थिते ततो ब्रह्मात्मसम्भूतं पूर्वस्वायम्भुवं प्रभुः आत्मानमेव कृतवान् प्रजापाल्ये मनुं द्विजा शतरूपां च तां नारीं तपो निर्धूत्य कल्मषां स्वायम्भुवो मनुर्दैवं पत्नीत्वे जगृहे प्रभो तस्मात् पुरुषात् देवे शतरूपाभ्यजायत प्रियव्रतोत्थानपादो प्रसूत्या कोटिसङ्गीतं कन्याद्वयं च धर्मज्ञ रूपोदार्यगुणान्वितं ददौ प्रसूतिं दक्षाय आकूतिं रुचये पुरा प्रजापते स जग्राह तयोर्यज्ञे स दक्षिणः पुत्रो यज्ञो महाभाग दम्पत्योर्मिथुनं ततः यज्ञस्य दक्षिणायां तो पुत्रा द्वादश जज्ञिरे यामा इति समाराख्यात् देवा स्वायम्भुवे मनो प्रसूत्यां च तथा दक्षश्चतस्रो विंशतिस्तथा ससर्ज कन्यास्तासां च सम्यक् नामानि मे शृणु श्रद्धा लक्ष्मी धृति तुष्टिर्मेधा पुष्टिस्तथा क्रिया बुद्धिर्लज्जा वपुशान्ति सिद्धि कीर्तिस्त्रयोदशे पत्न्यर्थं प्रतिजग्राह धर्मो दक्षायणी प्रभुः ताभ्यशिष्टाय वेयस्य एकादश सुलोचना ख्याति सत्यत सम्भूते स्मृति प्रीति क्षमा तथा सन्ततिश्चानसूया च ऊर्जा स्वाहा स्वधा तथा भृगुर्गवो मरीचिश्च तथा चैवाङ्गिरा मुनिः पुलश्च पुलहश्चैव क्रतुश्चर्षिवरस्तथा
अत्रिर्वसिष्ठो वह्निश्च पितरश्च यथाक्रमम् ख्यात्याद्या जगृह्यो कन्या मुनयो मुनिसत्तमा श्रद्धा कामं च लादर्पं नियमं धृतिरात्मजम् सन्तोषं च तथा तुष्टिर्लोभं पुष्टिरसूयता मेधा श्रुतं क्रियादण्डं नयं विनयमेव च बोधं बुद्धिस्तथा लज्जा विनयं वपुरात्मजम् व्यवसायं प्रजज्ञेव क्षेमं शान्तिरसूयता हिंसां भार्या तु धर्मस्य ततो जज्ञे तथा नृतम् कन्या च निकृतिस्ताभ्यां भयं नरकमेव च माया च वेदना चैव विथनं तुदमेतयो तयोर्जज्ञेथ वै माया मृत्युं भूतापहारिणम् वेदना स्वसुतं चापि दुःखं जज्ञेथ रौरवात् मृत्युर्व्याधिजराशोक तृष्णा क्रोधाश्च जग्निरे दुःखोत्तरा स्मृता ह्येते सर्वे चाधर्मलक्षणा नैषा पुत्रोऽस्ति वै भार्या ते सर्वे ह्युर्ध्वरेतसः रौद्राण्येत्या निरूपाणि विष्णुर्मुनिवरात्मजः नित्यप्रलयहेतुत्वं जगतोऽस्य प्रयान्ति वै दक्षो मरीचिरत्रिश्च भृग्वाद्याश्च प्रजेश्वराः जगत्यत्र महाभाग नित्यसर्गस्य हेतवः मनवो मनुपुत्राश्च भूपा वीर्यधराश्च ये सन्मार्गनिरताशौरास्ते सर्वे स्थितिकारिणः श्रीमैत्रेय उवाच येयं नित्यस्थितिर्ब्रह्म नित्यसर्गस्तथेरितः नित्याभावश्च तेषां वै स्वरूपं मम कथ्यताम् श्रीपराशर उवाच सर्गस्थितिविनाशाश्च भगवान् मधुसूदनः तैस्ते रूपेण चिन्त्यात्मा करोत्यव्याहतो विभुः नैमित्तिकप्राकृतिकस्तथैवात्यन्तिको द्विजा नित्यश्च सर्वभूतानां प्रलयोऽयं चतुर्विधः बाह्यो नैमित्तिकस्तत्र शेतेयं जगति पतिः प्रयाते प्राकृते चैव ब्रह्माण्डं प्रकृतो लयम् ज्ञानादात्यन्तिकं प्रोक्तो योगिनः परमात्मने नित्यः सदैव भूतानां यो विनाशो देवानिशम् प्रसूते प्रकृतिर्यातो सा सृष्टि प्रकृता स्मृता दैनन्दिने तथा प्रोक्ता यन्तरप्रलयादनो भूतान्यनुदिनं यत्र जायन्ते मुनिसत्तमा नित्यसर्गो हि स प्रोक्ता पुराणार्थविचक्षणे एवं सर्वशरीरेषु भगवान् भूतभावनः संस्थिता कुरुते विष्णुरुत्पत्तिस्थितिसंयमान् सृष्टिस्थितिविनाशानां शक्तयः सर्वदेहिषु वैष्णव्या परिवर्तन्ते मैत्रेयाहर्निशं समाह गुणत्रयमयं ह्येतद् ब्रह्मन् शक्तित्रयं महत् योति याति सत्यात्यैव परं न वर्तते पुनः इति श्रीविष्णुपुराणे प्रथमे अंशे सप्तमोऽध्यायः। अथ अष्टमोऽध्यायः रौद्र सृष्टि और भगवान तथा लक्ष्मी की सर्वव्यापकता का वर्णन। श्री पराशर उवाच कथितस्तामसा सर्गो ब्रह्मणस्ते महामुने रुद्र सर्गं प्रवक्ष्यामि तन्मे निगदतः शृणुः कल्पादावात्मनस्तुल्यं सुतं प्राध्यायतस्ततः प्रादुरासीत् प्रभोरङ्के कुमारो नीललोहितः रुरोद सुस्वरं सोऽथा प्राद्रवद्विजसत्तमः किं त्वं रोदसि तं ब्रह्म रुदन्तं प्रत्युवाचः नामदेहेति तं सोऽथा प्रत्युवाच प्रजापतिः रुद्रस्त्वं देवनाम्ना से मारो दीधैर्यमावः एवमुक्ता पुनः सोऽथा सप्तकृत्वो रुरोद वै ततोऽन्यानि ददौ तस्मै सप्तनामानि वै प्रभुः स्थानानि चेष्टमष्टानां पत्नीं पुत्रांश्च स प्रभुः भवं सर्वमथेशानं यथा पशुपतिं द्विजा भीममुग्रं महादेवमुवाच स पितामहः चक्रे नामान्यथेतानि स्थानान्येषां चकारसः सूर्यो जलं मही वायुर्वह्निराकाशमेव च दीक्षितो ब्रह्मणः सोमम् इत्येतास्तनवक्रमात् सुवर्चला तथैवोषाभिकेशे चापरा शिवा स्वाहा दिशस्तथा दीक्षा रोहिणी च यथाक्रमम् सूर्यादीनां द्विजश्रेष्ठ रुद्रादिर्नामभिसः पत्न्या स्मृता महाभागतदपत्यानि मे शृणु येषां सोते प्रसूतिभ्यामिदमापूरितं जगत् शनैश्चरस्तथा शुक्रो लोहिताङ्गो मनोजवः स्कन्दा सर्गोत सन्तानो बुधश्चानुक्रमः सुताः एवं प्रकारो रुद्रोऽसौ सतीं भार्यामनिन्दिताम् उपयेमे दुहितरं दक्षस्यैव प्रजापतेः दक्षकोपाश्च तत्याज सा सतीं स्वकलेबरम् हिमवद्दुहिता सार्भून् मेनायां द्विजसत्तमः उपयेमे पुनश्चोमा मन्नन्यां भगवान् हरः
देवो धातृविधातारो भृगो ख्यातिरसूयत श्रियं च देवदेवस्य पत्नीं नारायणस्य या श्रीमैत्रेय उवाच क्षेराब्दो श्री समुत्पन्ना श्रूयते मृतमन्थने भृगोख्यात्यां समुत्पन्ने एतद्दाह कथं भवान् श्रीपराशर उवाच नित्य वैसा जगन्माता विष्णु श्रीरनपायिने यथा सर्वगतो विष्णुस्तथैवेयं द्विजोत्तमा अथो विष्णुर्यं वाणी नीतिरेषा नयो हरिः बोधो विष्णुर्यं बुद्धि धर्मोऽसो सक्रिया तुयम् स्रष्टा विष्णुर्यं सृष्टि श्रीभूमिर्भूधरो हरिः सन्तोषो भगवान् लक्ष्मीस्तुष्टिमेत्रेय शाश्वते इच्छा श्रीर्भगवान् कामो यज्ञोऽसो दक्षिणात्विदम् आज्याहुतिरसो देवे पुरोडाशो जनार्दनः पत्नीशाला मुने लक्ष्मी प्राग्वंशो मधुसूदनः चितिर्लक्ष्मीर्हरिर्योपा इदमा श्रीभगवान् कुशः सामस्वरूपे भगवानुद्गीते कमलालया स्वाहा लक्ष्मीर्जगन्नाथो वासुदेवो हुताशनः शङ्करो भगवान् क्षौरिर्गौरी लक्ष्मी द्विजोत्तमः मैत्रेय केशव सूर्य तत्प्रभा कमलालया विष्णु पितृगण पद्मा सुधा शाश्वत पुष्टिदा द्योश्री सर्वात्मको विष्णुरवकाशोऽति विस्तरः शशाङ्क श्रीधर कान्ते श्रीस्तथैवानपायिने धृतिर्लक्ष्मी जगच्चेष्टा वायु सर्वत्र गो हरिः जलधिर्द्विज गोविन्दस्तद्वेला श्रीर्महामुने लक्ष्मी स्वरूपमिन्द्राणि देवेन्द्रो मधुसूदनः यमश्चक्रधर साक्षात् धूमोर्माण् कमलालया हृदय श्री श्रीधरो देव स्वयमेव धनेश्वरः गौरी लक्ष्मीर्महाभागा केशवो वरुणः स्वयं श्रीदेवसेना विप्रेन्द्र देवसेनापतिर्हरिः अवष्टम्भो गदापाणे शक्तिर्लक्ष्मी द्विजोत्तमः काष्ठा लक्ष्मीर्निमेषे स्वमुहूर्तोऽसौ कलात्वयम् ज्योत्स्ना लक्ष्मी प्रदीपोऽसौ सर्वेश्वरो हरिः लता भूता जगन्माता श्रीविष्णुर्द्रुमसंज्ञितः विभावरे श्रीर्दिवसो देवचक्रः गदाधरः वरप्रदो वरो विष्णुर्वधू पद्मवनालया नदस्वरूपे भगवान् श्रीनदीरूपसंस्थिता ध्वजश्च पुण्डरीकाक्ष पताका कमलालया तृष्णा लक्ष्मीर्जगन्नाथो लोभो नारायण परः रते रागश्च मैत्रेय लक्ष्मी गोविन्द एव च किं चाति बहुनोक्तेन संक्षेपेण तमुच्यते देवतिर्यं मनुष्यादो पुन्नाम भगवान् हरिः स्त्रीणाम्ने श्रेष्ठ विज्ञेया नानयोर्विद्यते परम् इति श्रीविष्णुपुराणे प्रथमे अंशे अष्टमोऽध्यायः अथ नवमोऽध्यायः दुर्वासा जी के शाप से इंद्र का पराजय। ब्रह्मा जी की स्तुति से प्रसन्न हुए भगवान का प्रकट होकर देवताओं को समुद्र मंथन का उपदेश करना तथा देवता और दैत्यों का समुद्र मंथन। श्री पराशर उवाच इदं च शृणु मैत्रेय यत्पृष्टोऽहमिह त्वया श्री संबंधं मयापेत तच्छ्रुतमासीन्मरीचितः दुर्वासा शङ्करस्यांशश्चराचर पृथिवीमिमाम् सददर्श स्रजं दिव्यां ऋषिर्विद्याधरे करे संतानका नामखिलं यस्या गन्धेन वासितम् अतिसेव्यम् अभूद्ब्रह्मन् तद्वनं वनचारिणाम् उन्मत्ता व्रतदृग्विस्त्रां दृष्ट्वा शोभनां स्रजम् तां ययाचे वरारोहं विद्याधरवधूं ततः याचिता तेन तन्वङ्गीं मालां विद्याधरङ्गना ददौ तस्मै विशालाक्षे सादरं प्रणिपत्यतम् तामादायात्मनो मूर्ध्नि सृजमुन्मत्तरोपधृक् कृत्वा सा विप्रो मैत्रेय परिबभ्राम मेदिनीं सददर्शतमायान्तन् मुन्मत्तैरावते स्थितम् त्रैलोक्याधिपतिं देवं सह देवेश चेपतिं तामात्मना सशिरसा सृजन्मुन्मत्त षट्पदाम् आदायामर राजाय चिक्षिपोन्मत्तवन्मुनिः गृहीत्वा मरराजेन स्रगैरावत्तमूर्धने न्यस्तार राजकैलास शिखरे जाह्नवी यथा मन्दाधकारिताक्षोऽसौ गन्धाकृष्टेन वारणः करेणाग्राय चिक्षेप तं सजं धरणीतले ततश्चक्रोध भगवान् दुर्वासा मुनिसत्तमः मैत्रेय देवराजं तं क्रुद्धश्चेदुवाचः दुर्वासा उवाच ऐश्वर्यमददुष्टात्मा न ते स्तब्धोऽसि वासवः
श्रियो धाम सृजं यस्त्वं मद्दत्तां नाभिनन्दसे प्रसाद इति नोक्तं ते प्राणिपात पुरस्सरम् हर्षोत्फुल्लकपोलेन न चापि शिरसा धृता मया दत्तामिमां मालां यस्मान्न बहुमन्यसे त्रैलोक्य श्रीरतो मूढा विनाशमुपयास्यते मां मन्यसे त्वं सदृशं नूनं शक्रेतरद्विजय अतो वमानमस्मास्तु मानिना भवता कृतं मद्दत्ता भवता यस्मात् क्षिप्ता माला महीतले तस्मात् प्रणष्टा लक्ष्मीकं त्रैलोक्यं ते भविष्यति यस्य संज्ञातकोपस्य भयमेते चराचरम् तं त्वं मामति गर्वेण देवराजान्वमन्यसे श्रीपराशर उवाच महेन्द्रो वारणस्कन्धादवतेद्यत्वरान्विताः प्रसादयामास मुनिं दुर्वास सकल्मषम् प्रसाद्यमानं सतदा प्रणिपात सुरस्तरम् प्रत्युवाच सहस्राक्षं दुर्वासा मुनिसत्तमः दुर्वासा उवाच नाहं कृपालुहृदयो न च मां भजते क्षमा अन्ये ते मुनया शक्र दुर्वास समवेहि माम् गौतमादिभिरन्ये त्वं गर्वमारोपितो मुधा अक्षान्ते सार सर्वस्वं दुर्वास समवेहि माम् वसिष्ठात्यर्दया सार स्तोत्रं कुर्वद्भिरुच्चके गर्वं गतोऽसि येनैवं मामप्यद्यावमन्यसे ज्वलज्जटाकलापस्य भ्रुकुटीकुटिलं मुखं निरीक्षकास्त्रिभुवने मम यो न गतो भयम् नाहं क्षमिष्ये बहुना किमुक्तेन शतक्रतो विडम्बनामिमां भूया करोष्यन्नुनयात्मिकां श्रीपराशर उवाच इत्युक्त्वा प्रययो विप्रो देवराजोपितं पुनः आरोह्यैरावतं ब्रह्मन् प्रययावरं रावतिम् ततः प्रभृत्य निःश्रेकं सशक्रं भुवनत्रयम् मैत्रेयासेत बस्ध्वस्तं संज्ञेक्षोणद्धिरोरुदम् न यज्ञासमवर्तन्त न तपस्यन्ति तापसाः न च दानादिधर्मेषु मनश्चक्रे तदा जनः निसत्त्वा सकला लोका लोभाद्युपहतेन्द्रियाः स्वल्पेऽपि हि बभूवुतस्ते साभिलाषा द्विजोत्तमः यतस्तत्त्वं ततो लक्ष्मी सत्त्वं भूत्यनुसारे च निःश्रेकाणां कुतः सत्त्वं विना तेन गुणः कुतः बलशौर्याद्यभावश्च पुरुषाणां गुणैर्विना लङ्घनीय समस्तस्य बलशौचाविवर्जितः भवत्या पद्वतमत लङ्घिता प्रथिता पुमान् एवमत्यन्तनिःश्रेके त्रैलोक्ये सत्त्ववर्जिते देवान् प्रतिबलोद्योगं चक्रुर्देते यदानवाः लोभाभिभूता निःश्रेका दैत्या सत्त्वविवर्जिताः श्रियाभिहीनिर्निःसत्त्विर्देवैश्चक्रुस्ततोरणम् विजितास्ते दशादित्यैरिन्द्राद्याच्छरणं ययोः पितामहं महाभागं हुताशन पुरोगमाः यथावत् कथितो देवीर्ब्रह्मा प्राह ततः सुरान् परावरेशं शरणं व्रजध्वरमसुरार्दनम् उत्पत्तिस्थितिनाशानां महेतुं हेतुमीश्वरम् प्रजापतिपतिं विष्णुं मनन्त पराजितम् प्रधानपुंसो रजयो कारणं कार्यभूतयो प्रणतार्तिहरं विष्णुं सवस्त्रेयो विदास्यते श्रीपराशर उवाच एवमुक्त्वा सुरान् सर्वान् ब्रह्मलोका पितामहः क्षेरोदस्योत्तरं तीरे तैरेव सहितो ययो स गत्वा त्रिदशै सर्वे समवेता पितामहः तुष्टाव वाग्भिरष्टाभे परावरपतिं हरिं ब्रह्मोवाच नमामि सर्वं सर्वेषाम् अनन्तमजमव्ययम् लोकधामं धराधारमप्रकाशमभेदिनं नारायणमणीयांसमशेषाणमणीयसाम् समस्तानां गरिष्ठं च भूरादीनां गरीयसाम् यत्र सर्वं यतः सर्वमुत्पन्नं मत्पुरःसरम् सर्वभूतश्च यो देव पराणामपि यः परः परः परस्मात् पुरुषात् परमात्मा स्वरूपदृक् योगिभिश्चिन्तते योऽसो मुक्तिर्हेतो मुमुक्षुभिः सत्त्वादयो न सन्ते स यत्र च प्राकृता गुणाः स शुद्धः सर्वशुद्धेभ्यः पुमानाद्य प्रसीदतु कालाकाष्ठमुहूर्तादि कालसूत्रस्य गोचरे यस्य शक्तिर्न शुद्धस्य स नो विष्णु प्रसीदतु प्रोच्यते परमेशो हि यशुद्धोऽप्युपचारतः प्रसीदतो स नो विष्णुरात्मा य सर्वदेहिनाम् यः कारणं च कार्यं च कारणस्यापि कारणं कार्यस्यापि च यः कार्यं प्रसीदस्तु स नो हरिः कार्यकार्यस्य यत् कार्यं तत् कार्यस्यापि यः स्वयं
तत्कार्यकार्यभूतो यस्ततश्च प्रणतस्मतम् कारणं कारणस्यापि तस्य कारणकारणम् तत्कारणानां हेतुं तं प्रणतास्म परमेश्वरम् भोक्तारं भोग्यभूतं च स्रष्टारं सृज्यमेव च कार्यकर्तृत्वस्वरूपं तं प्रणतास्म परं पदम् विशुद्धबोधवन्नित्यमजमक्षयमव्ययम् अव्यक्तमविकारं यत् विष्णु परमं पदम् न स्थूलं न च सूक्ष्मं यन् न विशेषणगोचरम् तत्पदं परमं विष्णु प्रणमाम सदामलम् यस्यायुतायुतांशांसे विश्वशक्तिर्यं स्थिता परब्रह्मस्वरूपं यत् प्रमाणमामतमव्यम् यद्योगिनः सद्योदुक्ता पुण्यपापक्षये क्षयम् पश्यन्ते प्रणवे चिन्त्यं तद् विष्णु परमं पदम् यन्न देवा न मुनयो न चाहं न च शङ्करः जानन्ते परमेशस्य तद् विष्णु परमं पदम् शक्तयो यस्य देवस्य ब्रह्म विष्णु शिवात्मिका भवन्त्या भूतपूर्वस्य तद् विष्णु परमं पदम् सर्वेशा सर्वभूतात्मन् सर्वसर्वाश्रयाच्युतः प्रसीद विष्णु भक्तानां भजनो दृष्टिगोचरम् श्रीपराशर उवाच इत्युदीरितमाकर्ण्यं ब्रह्मणस्त्रिदशास्ततः प्रणम्योचो प्रसीदेति भजनो दृष्टिगोचरम् यन्नायं भगवान् ब्रह्मा जानाति परमं पदम् तन्नतास्मा जगद्धाम तव सर्वगताच्युतः इत्यन्ते वचसस्तेषां देवानां ब्रह्मणस्तथा ओचुर्देवर्षयः सर्वे बृहस्पतिपुरोगमाः आद्यो यज्ञापमानेद्या पूर्वेषां यश्च पूर्वजः तन्नतास्मा जगत्स्रष्टो स्रष्टारमविशेषणम् भगवन् भूतभव्येश यज्ञमूर्तिधराव्ययः प्रसीद प्रणतानां त्वं सर्वेषां देहि दर्शनम् एष ब्रह्मा सहस्माभिरः रुद्रैः श्रीलोचनः सर्वादित्ये समं पूषा पावकोऽयं सहग्निभिः अश्विनौ वसवश्चैमे सर्वे चैते मरुद्गणाः साध्या विश्वे तथा देवा देवेन्द्रश्चायमीश्वरः प्रणाम प्रमणानाथ दैत्यसैन्ये पराजिताः शरणं त्वामनुप्राप्ता समस्ता देवतागणाः श्रीपराशर उवाच एवं संस्तूयमानस्तु भगवान् शङ्खचक्रधृक् जगाम दर्शनं तेषां मैत्रेय परमेश्वरः तं दृष्ट्वा ते तदा देवा शङ्खचक्र गदाधरम् अपूर्वरूपसंस्थानं तेजसां राशिमूर्जितम् प्रणम्य प्रणता सर्वे संक्षोभस्तिमिति क्षणाः तुष्टुभो पुण्डरीकाक्षं पितामह पुरोगमाः देवा ऊचुः नमो नमो विशेषस्त्वं त्वं ब्रह्मा त्वं पिनाकधृक् इन्द्रस्त्वमग्निपवनो वरुणः सविता यमः वसवो मरुतः साध्या विश्वे देवगणा भवान् योऽयं तवाग्रतो देव समीपं देवतागणः स्वत्वमेव जगत्स्रष्टा यतः सर्वगतो भवान् त्वं यज्ञस्त्वं वषट्कारस्त्वमोङ्कार प्रजापतिः विद्या वेद्यं च सर्वात्मं त्वमन्यं चाखिलं जगत् त्वामार्ता शरणं विष्णु प्रयाता दैत्यनिर्जिताः वयं प्रसीद सर्वात्मस्तेजसाप्याययस्वनः तावदार्तिस्तथा वाञ्छा तावन्नमोहस्तथा सुखम् यावन्नायाति शरणं त्वामशेषा घनाशनम् त्वं प्रसादं प्रसन्नात्मन् प्रपन्नानां कुरुष्वनः तेजसां नाथ सर्वेषां त्वशक्त्याप्यायनं कुरु श्रीपराशर उवाच एवं संस्तूयमानस्तु प्रणतेरमरहरिः प्रसन्नदृष्टिर्भगवान् निदमाह च विश्वकृत् तेजसो भवतां देवा करिष्याम्युपबृंहतम् वदाम्यहं यत् क्रियतां भवद्भिस्तदिदं सुराः आनेय सहिता दैत्ये क्षीराब्दौ सकलौषधे प्रक्षिप्यात्रामृतार्थता सकलादैत्यदानवै मन्थानं मन्दरं कृत्वा नेत्रं कृत्वा च वासुकिम् मथ्यताममृतं देवा सहाये मय्यवस्थिते सामपूर्वं च दैतेयास्तत्र साहाय्यकर्मणि सामान्यफलभोक्तारो यूयं वाच्या भविष्यथ मथ्यमाने च तत्राब्दो यत्समुत्पत्स्यते मृतम् तत्पानाद्बलिनो यूयं ममराश्च भविष्यथ तथा चाहं करिष्यामि ते यथा त्रिदशद्विषः न प्राप्स्यन्त्यमृतं देवा केवलं क्लेशभागिनः श्रीपराशर उवाच इत्युक्ता देवदेवेन सर्व एव तदासुराः सन्धानमसुरे कृत्वा यत्नवन्तो मृते भवन् नानौषधे समानीय देवदैत्ये यदानवाः छित्त्वा क्षीराब्धिपयसे शरदभ्रामलिप्सते
मन्थानं मन्दरं कृत्वा नेत्रं कृत्वा च वासुकिं ततो मथितुमारब्धा मैत्रेय्य तरसामृतम् विबुधा सहिता सर्वे यतः पुच्छं ततः कृताः कृष्णेन वासुकिर्दैत्या पूर्वकाये निवेशिताः ते तस्य मुखनिःश्वास वन्यतापहतत्विषः निस्तेजसो सुराः सर्वे बभूवोरमितोजसः तेनैव मुखनिःश्वास वायुर्नास्तद्बलाहके पुच्छप्रदेशे वर्षद्भिस्तदा चाप्यायिता सुराः क्षीरोदमध्ये भगवान् कूर्मरूपे स्वयं हरिः मन्थनात्रे तदिष्ठानं भ्रमतो भुन्महामुने रूपेणानेन देवानां मध्ये चक्रगदाधरः चकर्ष नागराजानं दैत्यमध्ये परेण च उपरयाक्रान्तवान् चैल बृहद्रूपेण केशवः तथा परेण मैत्रेय यत्र दुष्टं सुरासुरे तेजसा नागराजानं तथाप्ययितवन् हरिः अन्येन तेजसा देवानुपबृंहितवन् प्रभुः मध्यमाने ततस्तस्मिन् क्षीराब्धो देवदानवै हविर्धाम भवत्पूर्वं सुरभिसुरपूजिता जगमुर्मुदं ततो देवा दानवाश्च महामुने व्याक्षिप्ता चेतसश्चैव बभूवुस्तिमिति क्षणाः किमेतद्वितसिद्धानां दिविं चिन्तयतां ततः बभूववारुणी देवे मदाघूर्णितलोचनाः कृता वर्तः ततस्तस्मात् क्षीरोदाद्वासे सञ्जगत् गन्धेन पारिजातो भूद्देवस्त्रीनन्दनस्तरुः रूपोदार्य गुणोपेतस्तथा चाप्सरसां गणः क्षीरोदधे समुत्पन्नो मैत्रेय परमाद्भुतः तथा शेतांशुरभवत् गृहीतं महेश्वरः जगृहुश्चाभिषं नागा क्षीरोदाब्धे समुपस्थितम् ततो धन्वन्तरिर्देवं श्वेताम्बरधरस्वयं बिभ्रतकमण्डलुं पूर्णम् अमृतस्य समुत्थितः तथा स्वस्थ मनस्कास्ते सर्वे दैत्ये यदानवाः बभूवुर्मुदिता सर्वे मैत्रेया मुनिभिः सह तथा स्फुरत्कान्तिमते विकासकमले स्थिता श्रीदेवे पयसस्तस्मात् बुद्भूता धृतपङ्कजा तं तुष्टुवुर्मया सत्ता श्रीसूक्ते नमः ऋषयः विश्वावसुमुखास्तस्य गन्धर्वा पुरतो जगुः घृता चे प्रमुखास्तत्र नन्दृतुश्चाप्सरो गणाः गङ्गाद्या सरितस्तो ये स्नानार्थमुपतस्थिरे दिग्गजा हेमपात्रस्था मादाय विमलं जलम् स्नापया चङ्क्रिरे देवे सर्वलोकामहेश्वरीं क्षीरोदोरोपधृक्त्यस्य मालामम्लान पङ्कजाम् ददो विभूषणान्यङ्गे विश्वकर्मा चकारः दिव्यमाल्यं वरधरा स्नाता भूषणभूषिता पश्यतां सर्वदेवानां ययो वक्षस्थलं हरेः तया विलोकिता देवा हरिवक्षस्थलस्थया लक्ष्मा मैत्रेय सहसा परां निर्वृत्तिमागताः उद्वेगं परमं जग्मुर्दैत्या विष्णु परङ्मुखाः त्यक्ता लक्ष्म्या महाभागा विप्रचित्ति पुरोगमाः ततस्ते जगृहुर्दैत्या धन्वन्तरिकरस्थितम् कमण्डलुं महावीर्यार्यत्रास्ते मृतमुत्तमम् मायया मोहयित्वा तान् विष्णुश्रीरूपसंस्थितः दानवेभ्यस्तदादाय देव्येभ्यः प्रददौ प्रभुः ततः पपुसुरगणा शक्राद्यास्तदामृतम् उद्यतायुधनिस्त्रिंसां दैत्यास्तांश्च समभ्ययुः पेते मृते च बलिभिर्देवदैत्यश्च मुस्तदा बध्यमाना दिशो भेजे पातालं च विवेश वै ततो देवा मुदा युक्ता शङ्खचक्रगदाभृतम् प्रणिपत्य यथा पूर्वमाशास्तत्र विष्टपम् तथा प्रसन्नभासूर्या प्रयो स्वेन वत्मना ज्योतिंसि च यथा मार्गं प्रयोर्मुनिसत्तमा जज्वाल भगवांश्चोच्चे चारुदीप्तिर्विभावसुः धर्मे च सर्वभूतानां तदा मतिरजायत त्रैलोक्यं च श्रिया जुष्टं बभूव द्विजसत्तमः शक्रश्च त्रिदशश्रेष्ठ पुनः श्रीमान् जायत सिंहासनगत शक्र सम्प्राप्य त्रिदिवं पुनः देवराज्यस्थितो देवीं तुष्टावाब्जकरां ततः इन्द्र उवाच नमस्ते सर्वलोकानां जननीमब्जसम्भवां श्रियमुन्निद्रपाग्दाक्षीं विष्णुवक्षस्थलस्थितां पद्मालयां पद्मकरां पद्मपत्रान्निवीक्षणां वन्दे पद्ममुखीं देवीं पद्मनाभप्रियामहं त्वं सिद्धिस्त्वं सुधा स्वाहा सुधा त्वं लोकपावने सन्ध्या रात्रि प्रभाभूतिर्मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवी त्वं विमुक्ति फलदायिनी आन्वेक्षे के त्रये वार्ता दण्डनिस्थितमेव च
सौम्या सौम्य जगद्रूपे स्तुये तद्देवि पूरितम् कात्वन्या त्वामृते देवी सर्वयज्ञमयं वपुः अद्यास्ते देवदेवस्य योगि चिन्त्यं गदाभृता त्वया देवे परित्यक्तं सकलं भुवनत्रयम् विष्णष्टाप्रायमभवत् तेदानीं समेधितं दारापुत्रास्तथागार सुहृदा धन्यदान्निकम् भवत्येतन महाभागे नित्यं त्वद्वीक्षणानृणाम् शरीरारोग्यमैश्वर्यमरिपक्षक्षय सुखम् देवे त्वद्दृष्टिदुष्टानां पुरुषाणां न दुर्लभम् त्वं माता सर्वलोकानां देवदेवो हरे पिता त्वयेतद्विष्णुना चाम्ब जगद्व्याप्तं चराचरम् मा नः कोशं तथा गोष्ठं मा गृहं मा परिच्छदम् मा शरीरं कलत्रं च त्यजेथा सर्वपावने मा पुत्रान् मा सुहृद्वर्गं मा पशून् मा विभूषणम् त्यजेथा मम देवस्य विष्णुर्वक्षस्थलालये सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणे त्यजन्ते ते नरा सद्य सन्त्यक्ता ये त्वयामले त्वया विलोकिता सद्य शीलाद्यैरखिलर्गुणे कुलेश्वर्यश्च युज्यन्ते पुरुषा निर्गुणा अपि सश्लाघ्य स गुणी धन्य स कुलीन स बुद्धिमान् ससूरा स च विक्रान्तो यस्त्वया ते विवेक्षितः सद्यो वैकुण्यमायान्ते शीलाद्या सकला गुणाः पराङ्मुखे जगद्धात्रे यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणान् जिह्वापि वेदसः प्रसीद देवि पद्माक्षे मामस्मस्त्याक्षि कदाचन श्रीपराशर उवाच एवं श्रीसंस्तुता सम्यक् प्राह देवे शतक्रतुम् शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विजा श्री उवाच परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे वरं वृणीष्व यस्त्विष्टो वरदाहं तवागता इन्द्र उवाच वरदा यदि मे देवे वरार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्यं मे शमेस्तु वरः परः स्तोत्रेण यस्तथैतेन त्वं स्तोत्यस्तति सम्भवे स त्वया न परित्याज्यो द्वितीयोऽस्तु वरो मम श्री उवाच त्रैलोक्यं त्रेदश श्रेष्ठ न सन्त्यक्षामि वास्तव दत्तो वरो मया यस्ते स्तोत्राराधनतुष्टया यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः मां स्तोष्यन्ति न तस्याहं भविष्यामि पराङ्मुखे श्रीपराशर उवाच एवं ददो वरं देवे देवराजाय वै पुरा मैत्रेय्या श्रीर्महाभागा स्तोत्राराधनतोषिता भृगोख्यात्यां समुत्पन्ना श्रीपूर्वमुदधे पुनः देवदानवयत्नेन प्रसूतामृतमन्थने एवं यगा जगत्स्वामी देवदेवो जनार्दनः अवतारं करोत्येषा तदा श्रीस्तत्सहायिने पुनश्च पद्मादुत्पन्ना आदित्यो भुद्यदा हरिः यदा तुर्भाग्वगो रामस्तदा भूद्धरणे त्वयम् राघवत्वे भवत्सेता रुक्मिणी कृष्णजन्मने अन्येषु चावतारेषु विष्णोरेशानपायिने देवत्वे देवदेहेयं मनुष्यत्वे च मानुषे विष्णुर्देहानुरूपां वै करोत्येषान् मनस्तृणुम् यश्चेतच्छृणुयाञ्जन्म लक्ष्मा यश्च पठेन्नरः श्रियो न विच्युतिस्तस्य गृहे यावत् कुलत्रयम् पठ्यते येषु च वेयं गृहेषु श्रीस्तुतिर्मुने अलक्ष्मे कलहादार न ते स्वास्ते कदाचन एतत्ते कथितं ब्रह्मन् यन्मा त्वं परिपृच्छसे क्षेराब्दो यथा जात पूर्वं भृगुसुता सते इति सकल विभूत्यवाप्ति हेतो स्तुतिर्यमिन्द्र मुखोद्गता हि लक्ष्म्या अनुदिनमिह पठ्यते नृभिर्यै वसति न तेषु कदाचिदप्यलक्ष्मीः इति श्रीविष्णुपुराणे प्रथमे अंशे नवमोऽध्यायः अथ दशमोऽध्यायः भृगु अग्नि और अग्निश्वासादि पितरों की संतान का वर्णन। श्री मैत्रेय उवाच कथितं मे त्वया सर्वं यत् पृष्टोऽसि मया मुने भृगुसर्गत्र भृत्ये स सर्गो मे कथ्यतां पुनः। श्रीपराशर उवाच भृगोख्यात्यां समुत्पन्नं लक्ष्मीर्विष्णु परिग्रहः तथा धातृविधातारो ख्यात्यां जातो सुतो भृग आयतिर्नियतिश्चैव मेरो कन्ये महात्मनः भार्ये धातृविदास्त्रो ये तयोर्जातो सुता बुभौ प्राणश्चैव मृकण्डश्च मार्कण्डेयो मृकुण्डतः ततो वेदशिराजज्ञे प्राणस्यापि सुतं शृणु प्राणस्य तुतिमान् पुत्रो राजवाश्च ततो भवत् ततो वंशो महाभाग विस्तरं भार्गवो गतः
पत्नी मरेचे सम्भूते पूर्णमासमसूयता विरजा पर्वतश्चैव तस्य पुत्रो महात्मनः वंश संकीर्तने पुत्रान् वदिष्येऽहं ततो द्विजा स्मृतिश्चाङ्गिरसा पत्नीं प्रसूता कन्यकास्तथा सने बाले कुहुश्चैव राका चानुमतिस्तथा अनसूया तथैवातिर्जज्ञे निष्कल्मषान् सुतान् सोमं दुर्वाससं चैव दत्तात्रेयं च योगिनम् प्रेत्यां पुलस्त्य भार्यायां दत्तो लित्सुस्तुकोऽभवत् पूर्वजन्मनि योगस्य स्मृता स्वायम्भुवेन्तरे कर्दमश्चोवरेयाश्च सहिष्णुसुतास्त्रयः क्षमातो सुषवे भार्या पुलहस्त्या प्रजापतेः क्रतोश्च सन्ततिर्भार्यां बालखिल्या न सूयतः षष्टिपुत्रा सहस्राणि मुनीनामूर्ध्वरेतसाम् अङ्गुष्ठा पर्वमात्राणां जुलद्भास्कर तेजसाम् ऊर्जायां तो वसिष्ठस्य सप्ता जायन्त वै सुताः रजो गोत्रोर्ध्वबाहुश्च सवनश्च नगस्तथा सुतपा शुक्र इत्येते सर्वे सप्तर्षयो मलाः यो सावग्नभिमाने स्यात् ब्रह्मणस्तनयोग्रजः तस्मात् स्वाहा सुतान् लेभे त्रीनुदारो जसो द्विजा पावकं पवमानं तो शुचिं चापे जलाशिनम् तेषां तो सन्तता वन्ये चत्वारिंशच्च पञ्च च कथ्यन्ते वन्नयश्चेते पिता पुत्रत्रयं च यत् एवमेको न 50 वन्नयः परिकीर्तिताः पितरो ब्रह्मणा सृष्टा व्याख्याये मया द्विजा अग्नेष्वाता बर्हिषदोऽग्नयः साग्नयश्च ये तेभ्यः स्वदा सुते जज्ञे मेनां वेधारिणीं तथा ते उभे ब्रह्मवादिन्यो योगिन्यावप्युभे द्विजः उत्तम ज्ञान संपन्ने सर्वे समुदितर्गुणे इत्येषा दक्ष कन्यानां कथितापत्य सन्ततिः श्रद्धावान् संस्मरे नेतान् मनपत्यो न जायते इति श्री विष्णु पुराणे प्रथमे अंशे 10मोऽध्यायः अथ 11ओऽध्यायः ध्रुव का वनगमन और मरीचि आदि ऋषियों से भेंट। श्री पराशर उवाच प्रियव्रतोत्तानपादो मनो स्वायम्भुवस्यतु द्वौ पुत्रौ तु महावीर्यो धर्मज्ञो कथितो तव तयोरुत्तानपादस्य सुरुच्चामुत्तमस्तुतः अभीष्टायामबुद् ब्रह्मन् पितुरन्त्यन्तवल्लभः सुनीतिर्नामया राज्ञस्तस्यासिन महसि द्विजः सनाते प्रीतिमास्तस्यामबुद्ध्यस्या ध्रुवस्तुतः राजान् सनस्थितस्याङ्कं पितृभ्रातरमाश्रितम् दृष्टोत्तमं ध्रुवश्चक्रे तमारोढुं मनोरथम् प्रत्यक्षं भूपतिस्तस्य सुरुच्चानाभ्यनन्दत प्रणयेनागतं पुत्रमुत्सङ्गारोहणोत्सुकम् सपत्नी तनयं दृष्ट्वा तमङ्कारोहणोत्सुकम् स्वपुत्रं च तथारूढं सुरुचिर्वाक्यमब्रवीत् क्रियते किं वृथा वत्सा महानेश मनोरथ अन्य स्त्री गर्भजातेन ह्यः सम्भूय ममोदरे उत्तमोत्तम प्राप्यम् अविवेको हि वञ्चसे सत्यं सुतस्तुमप्यस्य किन्तु त्वं स्वं मया धृता एतद् राजासनं सर्वभूभिः संश्रयकेतनम् योग्यं मामैव पुत्रस्य किमात्मा क्लिश्यते त्वया उच्चर मनोरथस्तेयं मत्पुत्रस्यैव किं वृथा सुनित्यामात्मनो जन्म किं त्वया नावगम्यते। श्रीपराशर उवाच उत्सृज्य पितरं बालस्तच्छ्रुत्वा मातृभाषितम् जगाम कुपितो मातुर्निजाय द्विजमन्दिरम् तं दृष्ट्वा कुपितं पुत्रं मीषत्प्रस्फुरिताधरम् सुनीतिरङ्कमारोप्य मैत्रेयदमभाषत वत्सका कोपहेतुस्ते कश्च त्वां नाभिनन्दते को वजानाति पितरं वत्सयस्ते पराध्यते। श्रीपराशर उवाच इत्युक्त्वा सकलं मात्रे कथयामास तद्यथा सुरोचे प्राह भूपाल प्रत्यक्षमतिगर्विता विनिश्वस्येति कथिते तस्मिन् पुत्रेण दुर्मनाः स्वासक्षामीक्षणादेन सुनीतिर्वाक्यमब्रवीत्। सुनीतिरुवाच सुरुचे सत्यमाहेतं मन्दभाग्योऽसि पुत्रकः न हि पुण्यावतां वत्स सपत्नैरेव मुच्यते नोद्वेगस्तात् कर्तव्य कृतं यद् भवता पुरा तत्कोपहर्तुं शक्नोति दातुं कश्चाकृतं त्वया तत्त्वया नात्र कर्तव्यं दुःखं तद्वाक्यसम्भवम् राजासनं राजछन्नं वरावस्वरवारणा यस्य पुण्यानि तस्येते मद्वेतच्छाम्य पुत्रकः अन्यजन्म कृते पुण्ये सुरुच्यां सुरुचिर्नृपः भार्ये ते प्रोच्यते चान्या मद्विधा पुण्यवर्जिता पुण्योपचय सम्पन्नस्तस्या पुत्रस्तथोत्तमः
मम पुत्रस्तथा जातः स्वल्पपुण्यो ध्रुवो भवान् तथापि दुःखं न भवान् कर्तुमर्हति पुत्रकः यस्य यावत् तेनैव स्वेन तुष्यति मानवः यदि ते दुःखमत्यर्थं सुरुच्या वचसा भवन् तत्पुण्योपचये यत्नं कुरु सर्वफलप्रदे सुशीलो भव धर्मात्रा मैत्र प्राणिहिते रतः निम्नं यथाप प्रवणा पात्रमायान्ति सम्पदः ध्रुव उवाच अम्ब यत्त्वमिदं प्रार्थ प्रशमाय वचो मम नैतद्दुर्वससा भिन्ने हृदये मम तिष्ठते सोऽहं यथा यतेष्यामि यथा सर्वोत्तमोत्तमम् स्थानं प्राप्स्यमशेषाणां जगतामभिपूजितम् सुरोर्चेदयिता राज्ञस्तस्या जातोऽस्मि नोदरात् प्रभावं पश्यमिं बद्ध्वं हृदस्यापेतवोदरे उत्तमा स मम भ्राता यो गर्भेण धृतस्तया स राजासनमाप्नोतुं पित्रा दत्तं तथास्तु तत् नान्यदत्यमभिप्सामि स्थानमम्बस्त्व कर्मणाम् इच्छामि तदहं स्थानं यन्न प्राप पिता मम श्रीपराशर उवाच निर्जगाम गृहान् मातुरित्युक्त्वा मातरं ध्रुवः पुरा च निर्गम्य तस्तत् तद्बाहोपवनं ययौ सा ददर्श मुनिस्तत्र सप्तपूर्वागतान् ध्रुवः कृष्णाजिनोत्तरे येषु विष्टरेषु समास्थितान् स राजपुत्रास्तान् सर्वान् प्रणिपत्याभ्यभाषत प्रश्रयावनतः सम्यग् अभिवादनपूर्वकम् ध्रुव उवाच उत्तानपादतनयं मां निबोधत सत्तमाः जातं सुनित्यं निर्वेदात् युष्माकं प्राप्तमन्तिकम् ऋषयः ऊचुः चतुपञ्चाब्द सम्भूतो बालस्त्वं नृपनन्दनः निर्वेदकारणं किञ्चित् तव नाद्यापि वर्तते न चिन्त्यं भवता किञ्चित् दध्रियते भूपते पिताः न च वेष्टवियोगादे तव पश्याम बालकः शरीरे न च ते व्याधिरस्माभिरुपलक्ष्यते निर्वेदा किन्निमित्तस्ते कथ्यतां यदि विद्यते श्रीपराशर उवाच ततः स कथयामास सुरुच्या यदुदाहृतम् तन्निशम्य तथा प्रोचुर्मुनयस्ते परस्परम् अहो क्षात्रं परं तेजो बालस्यापि यदक्षमा सपत्न्या मातुरुक्तं यद् हृदयान्न सर्पते भो भो क्षत्रिय दादाय निर्वेदाद्यत्वयाधुना कर्तुं व्यवसितं तन्न कथ्यतां यदि रोचते यच्च कार्यं त्वयास्माभिः साहाय्यमवितुध्यते तदुच्यतां विवक्षस्त्वमस्माभिरुपलक्ष्यसे ध्रुव उवाच नाहमर्थमभिस्यामि न राज्यं द्विजसत्तमाः तस्थानमेकमिच्छामि भुक्तं नान्येन यत्पुरा एतन्मे क्रियतां सम्यक् कथ्यतां प्राप्यते यथा स्थानमग्रं समस्तेभ्यः स्थानेभ्यो मुनिसत्तमाः मरीचिरुवाच अनाराधित गोविन्दिर्नरस्थानं नृपात्मजा न हि सम्प्राप्यते श्रेष्ठं तस्मादाराधयच्युतम् अत्रे उवाच परपराणां पुरुषो यस्य तुष्टो जनार्दनः सा प्राप्नोत्यक्षयं स्थानं मे तत्सत्यं मयोदितम् अंगिरा उवाच यस्यान्तं सर्वमेवेदं मच्युतस्याव्ययात्मनः तामाराधय गोविन्दस्थानमग्रं यदिच्छसे पुलस्त्य उवाच परं ब्रह्म परं धाम योऽसो ब्रह्म तथा परं तमाराध्य हरिं याति मुक्तिमप्यति दुर्लभाम् पुलः उवाच इन्द्रमिन्द्र परं स्थानं यामाराध्य जगत्पतिं प्राप यज्ञपतिं विष्णुं तमाराधय सुव्रता क्रतुर्वाच यो यज्ञपुरुषो यज्ञो योगेशः परमः पुमान् तस्मिन् स्तुष्टे यद् प्राप्यं किं तदस्ति जनार्दने वसिष्ठ उवाच प्राप्नोस्याराधिते विष्णो मनसा यद्यजस्यसे त्रैलोक्यान्तर्गतं स्थानं किमु वत्सोत्तमोत्तमम् ध्रुव उवाच आराध्य कथितो देवो भवद्भिः प्रणतस्य मे मया तत्परितोषाय यज्जप्त्वं तदुच्यताम् यथा चाराधनं तस्य मया कार्यं महात्मनः प्रसाद सुमुखान्तन्मे कथयन्तो महर्षयः ऋषयः ऊचुः राजपुत्र यथा विष्णुराराधन परेन्द्रिरे कार्यमाराधनं तन्नो यथा वत्सोतुमर्हसि बाह्यार्थादखिला चित्तं त्याजयेत् तत्प्रथमं नरः तस्मिन्नेव जगद्धाम्नि तथा कुर्वेत निश्चलम् एवमेकाग्रचित्तेन तन्मयेन धृतात्मना जप्तव्यं यन्निबोधयेत् तन्न पार्थिवनन्दनः हिरण्यगर्भपुरुष प्रधाना व्यक्तरूपिणे ओम नमो वासुदेवाय शुद्धज्ञानस्वरूपिणे एतज्जजाप भगवान् जाप्यं स्वायम्भुवो मनः
पितामहस्तव पुरा तस्य तुष्टो जनार्दनः ददौ यथा विलसितां सिद्धिं त्रैलोक्यदुर्लभां तथा त्वमपि गोविन्दं तोषहेतत् सदा जपन्। श्रीविष्णुपुराणे प्रथमे अंशे एकादशोऽध्यायः। अथ द्वादशोऽध्यायः। ध्रुव की तपस्या से प्रसन्न हुए भगवान का आविर्भाव और उसे ध्रुवपद दान। श्री पराशर उवाच निशम्ये तदशेषेण मैत्रेय नृपते सुतः निर्जगाम वनः तस्मात् प्रणिपत्य सतान् ऋषीन् कृतकृत्यमिवात्मानं मन्यमानस्ततो द्विजा मधुसंज्ञं महापुण्यं जगाम यमुना तटं पुनश्च मधुसंज्ञेन दैत्येनाधिष्ठितं यतः ततो मधुवनं नानाख्यातमत्र महीतले हत्वा च लवणं रक्षो मधुपुत्रं महाबलं शत्रुघ्नो मधुरां नाम पुरीं यत्र चकारवे यत्र वै देवदेवस्य सान्निध्यं हरिमेधसः सर्वपापहरे तस्मिन् तपस्तीर्थे चकारसः मरीचिर्मुख्यर्मुनिभिर्यथोदिष्टमभूत्तदा आत्मन्यशेष देवे संस्थितं विष्णुममन्यत अनन्यचेतसस्तस्य ध्यायतो भगवन् हरिः सर्वभूतगतो विप्र सर्वभागवतो भवत् मनस्यावस्थिते तस्मिन् विष्णु मैत्रेय योगिनः न शशाकधराभारमुद्वोढुं भूतधारिणी वामपादस्थिते तस्मिन् नामार्धे न मेदिने द्वितीयं च न नामार्धं क्षितिर्दक्षिणतस्थिते पादाङ्गुष्ठेन सम्पेड्य यदा स वसुधां स्थितः तदा समस्ता वसुधा चचाल सह पर्वते नद्यो नद्या समुद्राश्च संक्षोभं परमं ययुः तक्षोभादमराक्षोभं परं जग्मुर्महामुने यामा नाम तदा देव मैत्रेय परमाकुलाः इन्द्रेण सह सम्मन्त्र्य ध्यानभङ्गं प्रचक्रमुः कूष्माण्डा विविधैरूपैर्महेन्द्रेण महामुने समाधे भङ्गमत्यन्तामारब्धा कर्तुमातुराः सुनेतिर्नाम तन्माता शास्त्रा तत्पुरतस्थिता पुत्रेति करुणां वाचा माहमायामती तदा पुत्रकास्मिन् विवर्तस्य शरीरात्य दारुणात् निर्बन्धो मया लब्धो बहुभिस्त्वं मनोरथे देनामेकं परित्यक्तम् अनाथं त्वं तुमर्हसि सपत्नी वचनाद्वत्स अगते स्त्वं गतिर्मम क्व च त्वं पञ्चवर्षीय क्व चैतद्दारुणं तपः निवर्ततां मनः कष्टात् निर्बन्धात् फलवर्जितात् कालः क्रीडनकानान्ते तदन्तेऽध्ययनस्थिते तथा समस्तभोगानां तदन्ते चेष्यते तपः कालः क्रीडनकानां यस्तव बालस्य पुत्रकः तस्मिस्त्वमिच्छसि तपः किं नाशायात्मनोरथः मत्प्रेते परमो धर्मो वयोवस्थाक्रियाक्रमम् अनुवर्तस्त्व मामोह निवर्तास्मादधर्मतः परित्यजति तत्स्वाद्य यदि तत्र भवान् तपः त्यक्षाम्यामिह प्राणास्ततो वै पश्यतस्तव। श्रीपराशर उवाच तां प्रलापवतीमेवं बाष्पाकुलविलोचनाम् समाहितमना विष्णो पश्यन्नपि न दुष्टवान् वत्स वत्स सुघोराणि रक्षांसेतानि भीषणे वनेभ्योद्यत शस्त्राणि समायान्त्यपगम्यताम् इत्युक्त्वा प्रययो साथ रक्षांसाविर्भवस्ततः अभ्युद्यतोग्रशास्त्राणि ज्वालामालकुलर्मुखे ततो नादानतीवोग्रान् राजपुत्रस्य ते पुरः मुमुचुर्दीप्तशस्त्राणि भ्रामयन्तो निशाचरा शिवाश्च शतशो नेतु सज्ज्वाला कवलिर्मुखे त्रासायतस्य बालस्य योगयुक्तस्य सर्वदा हन्यतां हन्यतामेषा छिद्यतां छिद्यतामयम् भक्ष्यतां भक्ष्यतां चायं मिथ्यचुस्ते निशाचराः ततो नानाविधान्नादान् सिंहोष्ट्रमकराननाः त्रासाय राजपुत्रस्य नेदुस्ते रजनीचराः रक्षांसि तानि ते नादा शिवास्तान्यायुधानि च गोविन्दासक्तचित्तस्य ययुर्नेन्द्रियगोचरम् एकाग्रचेता सततं विष्णुमेवात्मसंश्रयम् दृष्टवान् पृथिवीनाथ पुत्रो नान्यं कथञ्चन तथा सर्वासु मायासु विलीनासु पुनः पुनः संक्षोभं परमं जग्मुस्तत्परा भवशङ्किताः ते समेत्य जगद्योने मनादे निधनं हरिं शरण्यं शरणं यातास्तपसा तस्य तापिता देवा ऊचुः देवदेव जगन्नाथ परेश पुरुषोत्तम ध्रुवस्य तपसा तप्त्वां वयं शरणं गताः दिने दिने कलालेशे शशाङ्कं पूर्यते यथा तथा यं तपसा देव प्रयात्य धृतिमर्निशम् औतानपादितपसा वयमित्थं जनार्दन
भेतास्त्वां शरणं यातास्तपस्तस्तं निवर्तयः न विद्मः केशक्रत्वं सूर्यत्वं किमभिप्सते वित्तपाम्बुपसोमानां साभिलाषापदेषु किम् तदस्माकं प्रसीदेश हृदयाच्छल्यमुत्थर उत्तानपादतनयं तपसा सन्निवर्तय श्रीभगवानुवाच नेन्द्रत्वं न च सूर्यत्वं नैवाम्बुपदनेतशाम् प्रार्थयत्येष यमकामं तं करोम्यखिलं सुराः या तदेव यथा कामं स्वस्थानं विगतज्वराः निवर्तयाम्यहं बालं तपस्यासक्तमानसम् श्रीपराशर उवाच इत्युक्त्वा देवदेवेन प्रणम्य त्रजसास्ततः प्रयोस्वानिधिष्ठाने शतक्रतपुरोगमाः भगवानपि सर्वात्मा तन्मयत्वेन तोषितः गत्वा ध्रुवमुवाचेतं चतुर्भुजवपुर्हरिः श्रीभगवानुवाच औतानपादे भद्रं ते तपसा परितोषितः वरदोऽहमनुप्राप्तो वरं वरय सुव्रतः बाह्यार्थ निरपेक्षं ते मयि चित्तं यदा हितं तुष्टोऽहं भवतस्तेन तद्वृणीष्व वरं परम् श्रीपराशर उवाच श्रुत्वेथं गदितं तस्य देवदेवस्य बालकः उन्मीलिताक्षो ददृशे ध्यानदृष्टं हरिं पुरः शङ्खचक्रगदाशाङ्ग वरासिदमच्युतं किरीटिनं समालोक्य जगाम शिरसा महिम् रोमाञ्चिताङ्गं सहसा साध्वसं परमं गतः स्तवाय देवदेवस्य सचक्रे मानसं ध्रुवः किं वदामि स्तुतावस्य केनोक्तेनास्य संस्तुतिः इत्याकुलमतिर्देवं तमेव शरणं ययो ध्रुव उवाच भगवन्यदि मे तोषं तपसा परमं गतः स्तोतुं तदहमिच्छामि वरमेनं प्रयच्छ मे ब्रह्मादिर्यस्य वेदज्ञर्ज्ञायते यस्य नो गतिः तं त्वां कथमहं देवं स्तोतुं शक्नोमि बालकः त्वद्भक्ति प्रवणं ह्येतत् परमेश्वर मे मनः स्तोतुं प्रवृत्तं त्वत्पादौ तत्र प्रज्ञां प्रयच्छ मे श्रीपराशर उवाच शङ्खप्रान्तेन गोविन्दस्तम्भस्पर्शं कृतञ्जलिम् उत्तानपादतनयं द्विजवर्य जगत्पतिः अथ प्रसन्नवदनः सक्षणान् नृपनन्दनः तुष्टावा प्रणतो भूत्वा भूतधातारमच्युतम् ध्रुव उवाच भूमिरापो नलो वायो खं मनो बुद्धिरेव च भूतादेरादिप्रकृतिर्यस्य रूपं नतोऽस्मितम् शुद्धा सूक्ष्मोऽखिलव्यापे प्रधानात् परतः पुमान् यस्य रूपं नमस्तस्मै पुरुषाय गुणनाशिने भूरादीनां समस्तानां गन्धादीनां च शाश्वतः बुद्ध्यादीनां प्रधानस्य पुरुषस्य च यः परः तं ब्रह्मभूतमात्मानं मशेष जगतः पतिं प्रपद्ये शरणं शुद्धं त्वद्रूपं परमेश्वर बृहत्वादं बृहद्वच्च बृहद्रूपं ब्रह्म संज्ञितं तस्मै नमस्ते सर्वात्मा योगे चिन्त्या विकारिणे सहस्रशीर्षा पुरुषा सहस्राक्षा सहस्रपात् सर्वव्यापी भुवस्पर्शाद्यत्यदिष्टस्तशाङ्गुलम् यद्भूतं यच्च वैभव्यं पुरुषोत्तम तद्भवान् त्वत्तो विराट् स्वराट् सम्राट् त्वत्तश्चाप्यधिपौरुषः अत्यरिच्यत सोधश्च तिर्यगोर्ध्वं च वै भुवः त्वत्तो विश्वमिदं जातं त्वत्तो भूत भविष्यते त्वद्रूपधारिणश्चान्तर्भूतं सर्वमिदं जगत् त्वत्तो यज्ञः सर्वहुता प्रसदाज्यं पशुर्द्विधा त्वत्तरिच्छोत्तसामानि त्वत्तछन्दांसि जग्निरे त्वत्तो यजोश्च याजन्त त्वत्तो स्वाश्चैततो दतः गावस्त्वत्तः समुद्भूतास्त्वत्तो जा अवयो मृगाः त्वन्मुखाद् ब्रह्मणस्त्वत्तो बाहु क्षत्रमजायत वैश्यस्तव रुजा शूद्रास्तव पश्यद्वं समुद्गता अक्ष्णो सूर्यो नीलः प्राणः चन्द्रमा मनसस्तव प्राणोऽन्त स्वशिराज्जातो मुखादग्निरजायत नाभिनो गगनं द्यौश्च शिरसा समवर्ततः दिशा श्रोत्राक्षते पद्भ्यां त्वत्तः सर्वमभूदिदम् न्यग्रोधासु महानल्पे यथा बीजे व्यवस्थितः संयमे विश्वमखिलं बीजभूते तथा त्वये बीजादङ्कुरसम्भूतो न्यग्रोधस्थो समुत्थितः विस्तारं च यथा याते त्वत्तः सृष्टौ यथा जगत् यथा हे कदले नान्या त्वत्पत्रादपि दृश्यते एवं विश्वस्य नान्यस्त्वं त्वत्सायेश्वर दृश्यते लादने सन्धने सत्त्विन् त्वय्येका सर्वसंस्थितौ लादातापकरे मिश्रा त्वयि नो गुणवर्जिते पृथग्भूतैकभूताय भूतभूताय ते नमः प्रभूता भूतभूताय तुभ्यं भूतात्मने नमः व्यक्तं प्रधानपुरुषो विराट् सम्राट् स्वराट् तथा विभाव्यन्तेऽन्तःकरणे पुरुषेभ्यक्षो भवान्
सर्वस्मिन् सर्वभूतस्त्वं सर्वस्वरूपधृक् सर्वं त्वत्तस्ततश्चत्वं नमः सर्वात्मनस्थिते सर्वात्मकोऽसि सर्वेषां सर्वभूतस्थितो यतः कथयामि ततः किं ते सर्वं वेत्सेरति स्थितम् सर्वात्मन् सर्वभूतेषु सर्वसत्त्वसमुद्भव सर्वभूतो भवान् वेत्ति सर्वसत्त्वमनोरथम् यो मे मनोरथो नाथ सफलः स त्वया कृतः तपश्च तप्तं सफलं यद् दुष्टोऽस्ति जगत्पते श्रीभगवानुवाच तपसस्तत्फलं प्राप्तं यद् दुष्टो त्वया ध्रुव मद्दर्शनं हि विफलं राजपुत्र न ज्ञायते वरं वरय तस्मात् त्वं यथा भेमतमात्मनः सर्वं सम्पद्यते पुंसां मयि दृष्टे पथं गते ध्रुव उवाच भगवन् भूतभव्येश सर्वस्यास्ते भवन् हृदे किमज्ञातं तव ब्रह्मन् मनसा यन्मनयेक्षितं तथापि तुभ्यं देवेश कृतयिष्यामि यन्मया प्रार्थते दुर्विनीतेन हृदयेनाति दुर्लभम् किं वा सर्वजगत्स्रष्ट प्रसन्ने त्वयि दुर्लभम् त्वत्प्रसादफलं भुङ्क्ते त्रैलोक्यं मघवानपि नेतद्राजासनं योग्यं मजातस्य ममोदरात् इतर्गवादवोचन मां सपत्नीं मातुरुच्चके आधारभूतं जगतः सर्वेषामुत्तमोत्तमम् प्रार्थयामि प्रभुस्थानं त्वत्प्रसादात् दतो वयम् श्रीभगवानुवाच यत्त्वया प्रार्थते स्थानं मे तत् प्राप्स्यति वै भवान् त्वयाहं तोषितः पूर्वं मन्यजन्मनि बालक त्वमासीत् ब्रह्मणः पूर्वं मय्येकाग्रमतिः सदा माता पित्रोश्च शुश्रूषुर्निजधर्मानुपालकः कालेन गच्छता मित्रं राजपुत्रस्तवाभवत् यौवनेऽखिल भोगाढ्यो दर्शनीनोज्ज्वलकृतिः तत्सङ्गातस्य तां वृद्धिमवलोक्याति दुर्लभम् भवेयं राजपुत्रोऽहमिति वाञ्छा त्वया हृता ततो यथा विलसिता प्राप्ता ते राजपुत्रता उत्तानपादस्य गृहे जातोऽसि ध्रुव दुर्लभे अन्येषां दुर्लभं स्थानं कुले स्वायम्भुवस्य यत् तस्य दत्तपरं बालं येनाहं परितोषितः मामाराध्य नरो मुक्तिमवाप्नोत्यविलम्बितम् मय्यर्पितमना बाल किं स्वर्गादिकं पदम् त्रैलोक्यादधिके स्थाने सर्वाताराग्रहाश्रयः भविष्यन्ति न सन्देहो मत्प्रसादात् भवान् ध्रुवः सूर्यात् सोमस्तथा भौमः सोमपुत्रात् बृहस्पते शतार्कतनयादीनां सर्वक्षाणां तथा ध्रुवः सप्तर्षीणामशेषाणां ये च वैमानिकासुराः सर्वेषामुपरि स्थानं तव दत्तं मया ध्रुवः केचित् चतुर्युगं यावत् केचिन् मन्वन्तरं सुरा तिष्ठन्ति भवतो दत्ता मया वैकल्पसंस्थितिः सुनीतिरपि ते माता त्वत्प्रसादस्नाति निर्मला विमाने तारका भूत्वा तावत् कालं निवत्स्यते ये च त्वां मानवा प्रातः सायं च सुसमाहिताः कीर्तयिष्यन्ति तेषां च महत्पुण्यं भविष्यति श्रीपराशर उवाच एवं पूर्व जगन्नाथ देवदेवा जनार्दनाथ वरं प्राप्य ध्रुवस्थानं मध्यास्ते सा महामते स्वयं शुश्रूणाद्धर्म्यान् माता पित्रोश्च वै तथा द्वादशाक्षर महात्म्या तपसश्च प्रभावतः तस्याभिमान समृद्धिं महिमानं निरीक्षहे देवासुराणामाचार्य श्लोकमत्रोशना जगौ अहो स्यात्तपसो वीर्या महो स्यात्तपसा फलम् यदैनं पुरतः कृत्वा ध्रुवं सप्तर्षयः स्थिताः ध्रुवस्य जननीं चेयं सुनीतिर्नाम सुन्दृता अस्याश्च महिमानं क शक्तो वर्णयितुं भुवे त्रैलोक्याश्रयतां प्राप्तं परं स्थानं स्थिरायते स्थानं प्राप्ता परं धृत्वा या कुक्षे विवरे ध्रुवं यश्चेतत्कीर्तये नित्यं ध्रुवस्यारोहणं दिवे सर्वपापविनिर्मुक्ता स्वर्गलोके महीयते स्थानभ्रंशं न चाप्नोते दिवि वा यदि वा भुवे सर्वकल्याणसंयुक्तो दीर्घकालं स जीवते इति श्रीविष्णुपुराणे प्रथमे अंशे द्वादशोऽध्यायः अथ त्रयोदशोऽध्यायः राजावेन और पृथु का चरित्र। श्री पराशर उवाच ध्रुवाच्छिष्टिं च भव्यं च भव्या छम्बुर्व्यजायत षष्ठेराधत्त सुच्छाया पंचपुत्रान् कल्मषान् रिपुं रिपुञ्जयं विप्रं वृकलं वृकतेजसं रिपोराधत्त बृहते चाक्षुषं सर्वतेजसम् अजय जनत् पुष्करिण्यां वारुण्यां चाक्षुषो मनुं प्रजापतेरात्मजायां वीरणस्या महात्मनः मनोरजायन्त दश नड्वालायां महोजसः कन्यायां तपतां श्रेष्ठ वैराजस्य प्रजापते कुरु पुरुषतद्युम्न तपस्वी सत्यवाञ्छुचे अग्निष्टो मोतिरात्रश्च सुद्युम्नश्चेति ते नव अभिमन्युश्च दशमो नड्वलायां महोजसः
करो रजनयत्पुत्रान् षडाग्रे ये महाप्रभान् अङ्गं सुमन संख्यातिं क्रतुमङ्गिरसं शिविम् अङ्गात् सुनीतात्पत्यं वै वेनमेकमजायत प्रजार्थामृषयस्तस्य मन्मथुर्दक्षिणं करम् वेनस्य पाणो मतिते सम्बभूव महामुने वैन्यो नाम महीपालो य पृथुपरकीर्तितः येन दुग्धा मही पूर्वं प्रजानां हितकारणात् श्रीमैत्रेय उवाच किमर्थं मतितः पाणिर्वेनस्य परमर्षिभिः यत्र यज्ञे महावीर्य स पृथुर्मुनिसत्तमः श्रीपराशर उवाच सुनेथा नाम या कन्या मृत्योपशमतोऽभवत् अङ्गस्य भार्य सा दत्ता तस्यां वेनो व्यजायत समाता महदोषेण तेन मृत्योऽसुतात्मजः निसर्गदेश मैत्रेय दुष्ट एव व्यजायत अभिषिक्तो यदा राज्ये स वेनः परमर्षिभिः घोषयामास स यदा पृथिव्यां पृथिवीपतिः न यष्टव्यं न दातव्यं न होतव्यं कथञ्चनः भोक्ता यज्ञस्य कस्त्वन्यो ह्ययं यज्ञपतिप्रभुः ततस्तं ऋषयः पूर्वं सम्पूज्य पृथिवीपतिम् ऊचो सामकलं वाक्यं मैत्रेय समुपस्थिताः।